यत्कृपातमहं वन्दे परमानन्दमाधवम्। गतदिने अस्माभिः हरिदीक्षित मतेन परिमाणग्रहणस्य प्रयोजनं प्रतिपादितम्। यथा गतदिने अस्माभिः प्रतिपादितं हरिदीक्षित मते शब्दरत्नकारस्य मते अत्र सूत्रे परिमाणग्रहणं क्रियते। सम्यक् क्रियते। अत्र परिमाणग्रहणं नैव इष्टशाब्दबोधाय अपितु लिंगादिवत् प्रथमाभिधानाय सूत्रे परिमाणग्रहणं कृतमस्ति। कुतः सूत्रे लिंगग्रहणात् प्रातिपदिकार्थ शब्देन द्विकं प्रातिपदिकार्थः अंगीक्रियते। एवञ्च प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य तयेव शब्दाः उदाहरणानि भवितुमर्हन्ति। ये तावत् शब्दाः अर्थद्वयं बोधयन्ति। केवलं प्रवृत्ति निमित्तं तदाश्रय द्रव्यञ्च। अर्थद्वयातिरिक्तं लिंगादिकं यः शब्दः बोधयति स शब्दः प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य उदाहरणं भवितुं नार्हति। यथा उच्चैः निच्चैः इति अलिंगाः अव्यय शब्दाः केवलम् अर्थद्वयं बोधयन्ति। यथा उच्चैः इति उच्चैसिति प्रातिपदिकेन उच्चैस्त्वस्य उच्चैः पदार्थस्य च द्वयस्य बोधः भवति। अतः उच्चैः निच्चैः इमे अव्यय शब्दाः प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य उदाहरणानि भवन्ति। एवमेव स्त्री पुम नपुंसक शब्दाः इमे त्रयः शब्दाः तत्र प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्यैव उदाहरणानि। यद्यपि अत्र लिंगम अर्थः वर्तते स्त्रीत्वं पुंस्त्वं नपुंसकत्वं, किन्तु इमानि लिंगानि एव एतेषां शब्दानां प्रवृत्ति निमित्तानि। अतः लिंगस्य प्रवृत्ति निमित्तत्वात् इमे शब्दाः लिंग प्रवृत्ति निमित्तकाः शब्दाः उच्यन्ते। अर्थात् लिंगमेव प्रवृत्ति निमित्तं येषान्ते लिंग प्रवृत्ति निमित्तकाः। यथा स्त्री शब्दः अयं शब्दः तत्रैव प्रवर्तते यस्मिन् द्रव्ये मांसपिंडे स्त्रीत्व रूपं लिंगं भवति। अतः स्त्रीत्वमेव स्त्री शब्दस्य प्रवृत्ति निमित्तं। नपुंसक शब्दः तत्रैव प्रवर्तते यस्मिन् पदार्थे नपुंसकत्वम्। अतः नपुंसकत्व लिंगमेव अस्य शब्दस्य प्रवृत्ति निमित्तम्। अतः यद्यपि अत्र लिंगं वर्तते किन्तु लिंगमेव प्रवृत्ति निमित्तम्। यथा स्त्री शब्दः अत्र प्रवृत्ति निमित्तं स्त्रीत्वं, तदाश्रयः स्त्री पदार्थः एतद्द्वयमेव अस्मात् शब्दात् बुध्यते। अतः तन्मात्र बोधाय स्त्री शब्दात् पुंस शब्दात् नपुंसक शब्दात् प्रथमा विभक्ति जायते। एवञ्च स्त्री पुमान् नपुंसकम् इत्यादीनि रूपाणि सिद्ध्यन्ति। आहत्य उक्तमासीत् नागेश मते हरिदीक्षित मते नव्यानां मते प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य अलिंगाः लिंग प्रवृत्ति निमित्तक शब्दाः त्रयः स्त्री पुम नपुंसक शब्दाः एव उदाहरणानि। अन्ये जे नियत लिंगकाः सन्ति अनियत लिंगकाः वा सन्ति ते सर्वेपि शब्दाः लिंग मात्रस्य उदाहरणानि इति उक्तम्। यथा रामः तटः उभयत्रापि प्रवृत्ति निमित्तं तदाश्रयः, किन्तु तन्मात्रस्य क्वचित् बोधः न भवति, न च तन्मात्रस्य बोधः इष्यते। अपितु राम शब्देन यथा रामस्य रामत्वस्य अर्थद्वयस्य बोधः तथैव पुंस्त्वस्यापि बोधः अवश्यं भवति। अतः प्रातिपदिकार्थ मात्रे प्रथमा इत्यनेन राम शब्दादपि नागेश मते हरिदीक्षित मते प्रथमा भवितुं नार्हति। तथैव अनियत लिंगके तट शब्दे तटः तटत्वम् एतद् अर्थद्वयं तु प्रातिपदिकार्थ पदेन ग्राह्यम्। प्रवृत्ति निमित्तं तटत्वं तदाश्रयः तटः द्रव्यं
एतद्द्वयं प्रातिपदिकार्थपदग्राह्यं किन्तु तदतिरिक्तं पुंस्त्वादिकं लिंगं वर्तते। अतः लिंगाधिक्ये प्रातिपदिकार्थमात्रे प्रथमा इत्यंशेन तत्र प्रथमा नैव प्राप्ता। लिंगाधिक्ये प्रथमा विधानाय सूत्रे लिंगग्रहणं कार्यम् इति नागेशस्य अभिप्रायः। अयमेव अभिप्रायः भाष्यसम्मतः इति उक्तमेव अस्माभिः। इदानीं यथा नियतलिंगकेभ्यः अनियतलिंगकेभ्यश्च लिंगस्य आधिक्यात् तत्र प्रथमायाः अप्राप्तौ सूत्रे भगवता पाणिनिना लिंगग्रहणं कृतं। तदवदेव द्रोणादि शब्देभ्यः प्रातिपदिकार्थमात्रे प्रथमा इत्यंशेन लिंगमात्रे प्रथमा इत्यंशेन वा प्रथमा नैव प्राप्नोति। अतः तत्र परिमाणाधिक्ये प्रथमा विधानाय सूत्रे परिमाणग्रहणं पाणिनिना कृतं न तु इष्टशाब्दबोधाय। कुतः इति चेत् प्रतिपादितं मूले टीकायाञ्च अत्र द्रोण शब्दस्य पुंस्त्व विशिष्टे द्रोणे यदि शक्तिः स्यात् तावन्मात्रे तदा तु लिंगमात्रे प्रथमा इत्यंशेन प्रथमा कर्तुं शक्यते। किन्तु यथा द्रोण पदार्थे विशेष्ये पुंस्त्वम् अन्वेति पुंस्त्वं प्रकारतया भासते स्वरूप संबंधेन तदवत् परिमाणत्वेन परिमाण रूपः अर्थोपि अभेदेन विशेष्यान्वयी अर्थात परिमाणाभिन्नः पुंस्त्व विशिष्टः द्रोणः एतावत् पर्यन्तं द्रोण प्रातिपदिकस्य वाच्यार्थः एवञ्च द्रोण रूपे विशेष्ये यथा पुंस्त्वं विशेषणतया अन्वेति स्वरिमाणमपि द्रोण पदार्थे अभेदान्वयी। अतएव उक्तं मूले लिंगवद विशेष्यान्वयी। अत्र शब्दरत्ने लिखितं परिमाणत्वेन परिमाणमपि लिंगवद विशेष्यान्वयी। अत्र विशेष्यः द्रोण पदार्थः तदन्वयी यथा लिंगम तथैव विशेष्यान्वयी परिमाणत्वेन परिमाणमपि वर्तते। एवञ्च प्रकृते द्रोण शब्दे प्रवृत्ति निमित्तं द्रोणत्वं तदाश्रयः द्रोणः एतद्द्वयं नव्यमते प्रातिपदिकार्थः। तन्मात्रस्य बोधः क्वापि न विवक्ष्यते अपितु तदतिरिक्तस्य लिंगस्यापि बोधः। इदानीं लिंगाधिक्येपि प्रथमा कर्तुं न शक्यते यतो हि तदतिरिक्तं केवलं लिंगबोधः नैव विवक्षितः लिंगापेक्षयापि परिमाणत्वेन परिमाणबोधोपिष्टः। एवञ्च प्रातिपदिकार्थः प्रवृत्ति निमित्तं तदाश्रयः एतद्द्वयं तदतिरिक्तं पुंस्त्वादि लिंगं लिंगापेक्षयापि अत्र परिमाणत्वेन परिमाणम् अधिकं वर्तते। अतः मात्रग्रहणात् परिमाणाधिक्ये लिंगमात्रे प्रथमा इत्यंशेन प्रथमा नैव प्राप्ता। अतः परिमाणाधिक्येपि प्रातिपदिकार्थे प्रथमा यथा स्यात् इत्येतदर्थं सूत्रे परिमाणग्रहणं कृतं न तु इष्टशाब्दबोधाय। एवञ्च यथा प्रातिपदिकार्थे इत्यंशेन स्वार्थे प्रथमा लिंगमात्रे प्रथमा इत्यंशेनापि स्वार्थे प्रथमा अर्थात प्रातिपदिकार्थापेक्षया यत्र लिंगम अधिकं भासते ततः स्वार्थे प्रातिपदिकार्थे प्रथमा। तदवत् द्रोण शब्दादपि प्रातिपदिकार्थापेक्षया लिंगापेक्षया यत्र परिमाण मात्रम अधिकं भासते तत्रापि स्वार्थे प्रथमा इति रीत्या द्रोण शब्दादपि प्रातिपदिकार्थे व प्रथमा भवति। एवञ्च द्रोणः इत्यत्र प्रथमा साधनाय प्रथमोत्पत्तये सूत्रे परिमाणग्रहणं कृतं न तु द्रोणो व्रीहि एतद् वाक्यजन्य शाब्दबोधे परिच्छेद्य परिच्छेदक भाव संबंधस्य भानाय सूत्रे परिमाणग्रहणं कृतं। अतः दीक्षितोक्तं सर्वं भाष्य विरुद्धम् इति प्रतिपादयति इदानीं हरिदीक्षितः। अतः उदाहरणमपि
यत् तत्तं भट्टोजि दीक्षितेन द्रोणो ब्रीहिरिति वाक्यं भाष्यकृता परिमाण मात्रे प्रथमा इत्यादीनि पदानि एव उदाहरणत्वेन दत्तानि वाक्यं क्वापि उदाहरण रूपेण भाष्यकृता नैव दत्तम् अतः दीक्षितोक्तं परिमाण मात्रे प्रथमा इत्यस्य यदुदाहरणं द्रोणो ब्रीहिरिति वाक्यं तदुदाहरणमपि भाष्य विरुद्धम् अतः इदानीं द्रोणः इत्येव उदाहरणं द्रोणः ब्रीहिः इति प्रयोगः कर्तुं न शक्यते कुतः भाष्यमते हरिदीक्षितमते नागेशमते द्रोण शब्दात् परिमाणाधिक्ये प्रातिपदिकार्थेव प्रथमा अतः द्रोणो ब्रीहि इत्यत्र सुप्रत्ययस्य अतिरिक्तः परिमाण रूपः अर्थः नास्ति सुप्रत्ययः द्योतकमात्रम् अतः इदानीं द्रोण रूप नामार्थस्य ब्रीहि रूप नामार्थे अभेदान्वयः स्यात् नामार्थयोर अभेदेव संसर्गः इति व्युत्पत्तेः तथा च द्रोणाभिन्नः ब्रीहि इति अनिष्टः शाब्दबोधः स्यात् इति कृत्वा द्रोणो ब्रीहि इति वाक्यं न साधु इति हरिदीक्षितस्य अभिप्रायः यया रीत्या साधुत्वं प्रतिपाद्यते भट्टोजि दीक्षितेन तया रीत्या अस्य वाक्यस्य साधुत्वं नास्ति कुतः इदं वाक्यं लोके नैव प्रयुज्यते किन्तु कश्चन वदति भो क्वचित् क्वचित् प्रयोगः दृश्यते तत्रापि अस्य सन्देहः अयं वदति यदि क्वचिदस्य प्रयोगः तर्हि लक्षणया अस्य वाक्यस्य साधुत्वं वक्तव्यम् अभिधया तादृशम् अर्थं वक्तुम् इदं वाक्यम् असाधु एव न तु साधु तत्र द्रोण परिच्छेद्यो ब्रीहि इत्यर्थे तत्र अभिधा रूपवृत्त्या अस्य वाक्यस्य प्रयोगः कर्तुं न शक्यते कुतः द्रोण शब्दादपि परिमाणाधिक्ये स्वार्थेव प्रथमा प्रातिपदिकार्थेव प्रथमा अतः अभेदान्वयः एव न तु परिच्छेद्य परिच्छेदक भाव संबंधेन अन्वयः अतः द्रोणः ब्रीहि इति वाक्यम् अभिधया साधु नास्ति यदि अयं प्रयोगः क्वचित् वर्तते तर्हि यथा सिंहो माळवकः इत्यत्र सिंह पदार्थस्य माळवक पदार्थे लक्षणया अभेदान्वयं संपाद्य साधुत्वमुच्यते तद्वत् अत्रापि लक्षणा आश्रयणीया अस्य वाक्यस्य साधुत्व बोधाय लक्षणा कथं भवति यत्र सामान्यतः उच्यते अत्र द्रोण पदस्य पूर्वं परिमाणाभिन्न द्रोणे अर्थे शक्यार्थे प्रथमा एवंच द्रोणः इत्यनेन द्रोण पदार्थस्य बोधः तदा ब्रीहि पदार्थेन साकम् अभेदान्वयः नास्ति अभेदान्वयः बाधितः अतः यथा काव्य प्रकाशे तत्र अन्वयानुपपत्त्या तात्पर्यानुपपत्त्या वा लक्षणायाः बीजद्वयम् अस्माभिः वैयाकरणैः मीमांसकैश्च लक्षणायाः बीजं क्वचित् अन्वयानुपपत्तिः क्वचित् तात्पर्यानुपपत्तिः लौकिकेषु वाक्येषु सर्वत्र तात्पर्यानुपपत्त्या अस्माभिः तत्तदर्थे लक्षणा क्रियते किंतु वैदिक वाक्येषु वक्तुः इच्छा रूपस्य तात्पर्यस्य अभावात् आयुर्वैघृतम् इत्यादिषु अन्वयानुपपत्तिरेव लक्षणा बीजम् इति अस्माभिः वैयाकरणैः मीमांसकैश्च उच्यते यैस्तावत् वेदस्य अनादित्वम् अंगीक्रियते नैयायिकैस्तु सर्वत्र तात्पर्यानुपपत्त्या एव निर्वाहे अन्वयानुपपत्तेः लक्षणायाः कारणत्वं नैव कल्पनीयम् इति वदन्ति वेदेपि तत्र ईश्वरस्य तात्पर्यम् अस्ति वेदस्य वक्ता तत्र ईश्वरः अतः तात्पर्यानुपपत्तिरेव सर्वत्र कारणम् इति ते वदन्तु अस्तु नाम इदानीं यदा पदसिद्धेः परं तत्र सुबन्त निर्माणानन्तरं यदा सिंहो माळवकः इति प्रयोगः संजातः पद प्रयोग काले अन्वयानुसंधान पूर्वकं यदा लक्षणा भवति तदा लक्षणया
सिंहपदेन सिंह सदृशस्य माणवकस्य बोधः सिंह सदृशः माणवक एव अतः अभेदान्वयेन सिंह सदृशा भिन्नो माणवकः इति सामान्यतः बोधः जायते अन्येषां सिद्धान्ते तथैव सामान्य दृष्ट्यात्र ब्रूमश्चेत् यथान्ये वदन्ति द्रोणपदस्य द्रोणपरिमिते लक्षणा क्रियते यथा सामान्यतः उच्यते वस्तुतः अस्माकम् अयं सिद्धान्तः नास्ति तद्वच्मि इदानीमेव तत्र द्रोणपदस्य द्रोणपरिमिते लक्षणा एवञ्च अत्र द्रोणपदस्य लक्षणया द्रोणपरिमितः अर्थः द्रोणपरिमितस्य व्रीहिः उभयोः अभेदान्वयेन द्रोणपरिमिता भिन्नो व्रीहिः इति इष्टः शाब्दबोधः सिद्ध्यति लक्षणया अतः इष्ट शाब्दबोध संपादनाय सूत्रे परिमाणग्रहणं कर्तव्यम् इति नास्ति अतः परिमाणग्रहणस्य इष्ट शाब्दबोधः फलं नास्ति अपितु परिमाणाधिक्ये यथान्यासे प्रातिपदिकार्थ मात्रे प्रथमा इत्यंशेन लिंग मात्रे प्रथमा इत्यंशेन वा प्रथमायाः अप्राप्तौ सत्यां तत्र प्रथमा विधानाय लिंग ग्रहणम् एवञ्च द्रोणः खारी आढकं पदानि एव उदाहरणत्वेन वक्तव्यानि न तु वाक्यम् अत्र एका पंक्ति आगता लक्षणा विषये मया तु सामान्यतः अन्यरीत्या प्रतिपादितम् इदानीं शब्दरत्नकारः वदति लक्षणा तावत् लक्षणायाः स्वरूपं नैयायिकैः मीमांसकैः भिन्नं भिन्नम् उच्यते तत्र शक्य संबंधो लक्षणा इति भवद्भिः सर्वैः श्रुतमेव यथा गंगायां घोषः यदा अन्वय बाधः तदा गंगापदस्य तट रूपे अर्थे लक्षणा क्रियते अतः तट रूपः अर्थः लक्ष्यार्थः लक्षकश्च शब्दः गंगा शब्दः किंतु लक्षणा नाम का इदानीं लक्षणा का यदा उच्यते तदा शक्य संबंधः लक्षणा गंगा पदस्य साक्षात् शक्ति रूपः संबंधः जल प्रवाहेण साकं वर्तते अतः गंगा पद जल प्रवाह रूपर्थयोः शक्ति संबंधः अभिधा संबंधः किंतु गंगा पद शक्यः यह जल प्रवाह रूपः अर्थः तस्य सामीप्य संबंधः तटे वर्तते अतः स्वशक्यस्य गंगापद शक्यस्य तटेन साकं यस्तावत् सामीप्य संबंधः संयोग संबंधः ससंबंधः एव लक्षणा अतेन संबंधेन तटार्थस्य उपस्थितिः तटार्थस्य च बोधः पूर्वं किं भवति यदा गंगायां घोषः इति उच्यते तदा गंगापद श्रवणानन्तरं तत्संबद्धस्य जलप्रवाहस्य उपस्थितिर्भवति किंतु तत्र तटरूप घोषरूप पदार्थस्य आधाराधेय भाव संबंधस्य बाधात् तत्र अर्थ संबंधस्य अन्वेषणं क्रियते तर्हि गंगा संबद्धः अर्थः जलप्रवाह तत्संबंधः कुत्र वर्तते इति गवेषणायां तटपदार्थः समायाति तटपदार्थस्य उपस्थिति अतः तटपदार्थस्य बोधो जायते अतएव लक्षणा आरोपिता क्रिया इति उच्यते वस्तुतः यथा शक्ति रूपः संबंधः शब्दे भवति तथा लक्षणा रूपः सामीप्य संबंधः शब्दे नास्ति अपितु शब्द वाच्य अर्थे वर्तते यतो हि गंगा शब्दस्य तटार्थेन साकं सामीप्य संबंधः नास्ति अपितु तटपद वाच्यस्य जलप्रवाहस्य तटरूपेण अर्थेन साकं सामीप्य संबंधः अतः अर्थगतः संबंधः शब्दे आरोप्यते लक्षणा कुत्र इदानीम् अस्माभिः प्रदर्श्यते पदे अतः आरोपिता क्रिया अर्थगतः संबंधः यतः शब्दे आनीतः आरोपितः अतएव आरोपिता क्रिया इति उच्यते
अतः न्यायादिषु शास्त्रेषु लक्षण एका भिन्ना वृत्तिः निगद्यते, किन्तु अस्माभिः वैयाकरणैः सर्वे सर्वार्थवाचकाः सति तात्पर्ये इति नियमः अंगीक्रियते। अतः यथा गंगापदस्य शक्यार्थः जलप्रवाहः तथैव गंगापदस्य शक्यार्थः तटरूपो अर्थोपि वर्तते। गंगापदे तादृशं सामर्थ्यमस्ति लोके यावन्तः अर्थाः तावतः सर्वान् अर्थान् वक्तुं क्षमः गंगा शब्दः सति तात्पर्ये। अतएव सर्वे सर्वार्थवाचकाः इति उच्यते। अतएव कश्चन वदति घटपदेन कथं न पटार्थस्य बोधः, तदा तत्रैव नागेशः वदति व्यंजनया वदति भ्रान्तोऽसि सति तात्पर्ये इति उक्तम्। घटपदेन पटार्थ बोधने कस्यचित् तात्पर्यं नास्ति इति कृत्वा पटार्थ बोधनाय घट शब्दस्य प्रयोगः न भवति। अतः लक्षणा अस्माभिः नाङ्गीक्रियते। अत्र च उच्यते लक्षणया द्रोणपदेन द्रोणपरमितस्य बोधः तथा च अभेदान्वयः। अतएव अत्र ग्रन्थः अग्रे वदति अत्र मनमते लक्षणा नास्ति शक्तिरेव, शक्तेस्तावत् द्वैविध्यम्, एका प्रसिद्धा शक्ति अपरा अप्रसिद्धा शक्ति, अयं विषयः भवद्भिः ज्ञायते, अतः तत्र वयं नैव गच्छामः। इदानीं प्रश्नः, यः शब्दः सिंह रूपे अर्थे शक्तः स शब्दः कथं माणवकं बुर्यात्? यतो हि सर्वेषां शब्दानां प्रवृत्ति निमित्तं भवति। यत्र यस्य शब्दस्य प्रवृत्ति निमित्तं तमेव अर्थं वक्तुं सः शब्दः तस्मिन् अर्थे प्रयुज्यते। यथा घट शब्दस्य प्रवृत्तेः प्रयोगस्य निमित्तं कारणं घटत्वं जातिः, सा च घटत्व जातिः घट द्रव्ये वर्तते। अतः घट रूपे द्रव्ये एव घट शब्दस्य प्रयोगः, पट रूपे द्रव्ये घटत्व जातिर्नास्ति, अतः पट रूपे द्रव्ये घट शब्दस्य प्रयोगो न भवति। कुतः घट शब्दस्य यत् प्रवृत्ति निमित्तं घटत्वं तच्च घटत्वं घटे वर्तते, पटे नास्ति। यदि घट शब्दस्य प्रवृत्ति निमित्तं पटत्वेपि स्यात् तदा तत्रापि तस्य शब्दस्य प्रयोगः भवितुम् अर्हति। यतो हि वास्तविक प्रवृत्ति निमित्त ज्ञानमादाय यथा शब्दानां प्रवृत्तिः तथैव आरोपित प्रवृत्ति निमित्तमादाय, अर्थात प्रवृत्ति निमित्त ज्ञानं तत्र प्रमात्मकं भवेत् भ्रमात्मकं वा भवेत्, उभयत्रापि शब्दस्य प्रयोगः भवति। अतएव यद्यपि सिंह शब्दस्य प्रवृत्ति निमित्तं सिंहत्वं, सिंहत्वं तावत् पशुत्व व्याप्ति जातिः, सा च जातिः सिंह रूपे पशु वर्तते, माणवके सिंहत्वं नास्ति। अतः तत्र सिंह शब्दस्य शक्त्या प्रयोगः कर्तुं न शक्यते। किन्तु कथं प्रयोगः? तत्र वैयाकरणे उच्यते सिंह शब्दस्य यत् प्रवृत्ति निमित्तं सिंहत्वं तस्य सिंहत्वस्य आरोपः सिंह विशेषे पशु क्रियते। अर्थात पशु पदार्थे सिंहत्वम् आरोप्यते। इदानीं पशु पदार्थे सिंहत्वस्य ज्ञानं जातम्। अतः सिंह पदस्य प्रवृत्ति निमित्त ज्ञानं यथा सिंहे पशु तथैव माणवकेपि जातम्। तत्र पशु सिंहत्वस्य प्रमात्मकं ज्ञानं, माणवके सिंहत्वस्य आरोपात्मकं ज्ञानं, किन्तु ज्ञानं तु जातम्। अतः तत्र सिंह पदस्य माणवकेपि प्रवृत्तिर्भवति। इदानीं तर्हि प्रश्नः भवति, भो सिंहत्वस्य आरोपः माणवकेव कथं सर्वत्र आरोपः क्रियतां? तदा उच्यते किंचित् सादृश्यं भवति तत्रैव आरोपः। कश्चन धर्मः प्राप्यते तदा एव आरोपः।
अतः इदानीं सिंहवृत्ति यत् शौर्यं कौर्यम् इत्यादि गुणः तत्तुल्य। अतः गुणं दृष्ट्वा सिंह शब्दस्य यत् प्रवृत्ति निमित्तं तस्य आरोपः यदा सिंहत्व ज्ञानं तदा तत्रापि सिंह पदस्य प्रयोगः अभिधया एव कर्तुं शक्यते, लक्षणायाः आवश्यकता नास्ति। अतएव इदानीं प्रोच्यते लक्षणा च मन्मते, लक्षणा शब्दः व्यवहारः क्रियताम् किंतु सा लक्षणा अतिरिक्ता वृत्तिति न अपितु अप्रसिद्धा शक्तिरेव अत्र लक्षणा पदेन उच्यते। तस्याः लक्षणायाः स्वरूपं किं तदा उच्यते शक्यतावच्छेदक आरोप एव लक्षणा। पश्यतु इदानीं सिंह पदस्य शक्यः सिंहः, शक्यता सिंहे, शक्यतावच्छेदकं सिंहत्वं, तस्य सिंहत्वस्य माळवके जह आरोपः स आरोप पदार्थ एव लक्षणा पदेन उच्यते। आरोपानन्तरं प्रवृत्ति निमित्त ज्ञानात् शक्त्या एव सिंह पदं माळवके प्रवर्तते। इदानीं लक्षणायाः उपयोगिता नास्ति। अतः शक्यतावच्छेदक आरोपेव लक्षणा। प्रकृतेपि द्रोणत्वं यद्यपि परिच्छेदके किंतु द्रोणपद शक्यतावच्छेदकं द्रोणपद प्रवृत्ति निमित्तं यद्द्रोणत्वं तद्द्रोणत्वं ब्रीहौ परिच्छेदे आरोप्यते। अतः ब्रीहि पदार्थेपि यदा द्रोणत्वस्य ज्ञानं तदा ब्रीहि रूपे अर्थेपि द्रोण शब्दस्य प्रयोगः। एवंच यथा नीलो घटः इत्यत्र नील घटौ उभौ शब्दौ एकमेव घट पदार्थं ब्रूतः, तथैव प्रकृते एकमेव ब्रीहि पदार्थं द्रोण ब्रीहि पदे ब्रूतः। अतः अत्र अभेदान्वयः भवितुमर्हति, अभेदान्वयस्य अनुपपत्तिः नास्ति। तत्र बोधे भेदः कश्चित् अवश्यमस्ति। तत्र केचन वदन्ति अत्र आरोपित द्रोणत्वान् ब्रीहि इति बोधः। कुतः? तत्र आरोपादिकं शाब्दबोध विषयः, तत्र वास्तविकं द्रोणत्वं तु द्रोणे भवति, किंतु ब्रीहौ यद् द्रोणत्वं तत् वास्तविकं नास्ति, आरोपितमेव। एवंच आरोपित द्रोणत्वद् अभिन्नः ब्रीहिः इति बोधः। केचन वदन्ति नैव, द्रोणत्वद् अभिन्नः ब्रीहि एतावन् मात्रं बोधः, आरोप इत्यादिकं तु पश्चात् मानस बोधः। यतो हि संपूर्णं वाक्यं तु न स्मर्यते अस्माभिः। काव्य प्रकाशे साहित्यिकैः उच्यते यत् भो आरोपादिकं शाब्दबोध विषयः न भवति। अन्यथा क्वचित् क्वचित् टीकायाम् अस्ति कचतः त्रस्यति वदनम्। अस्मिन् वाक्ये कच पदस्य राहु पदार्थे लक्षणा, तत्र वदनं नाम मुखम, तस्य चंद्रे लक्षणा। अतः कचतः अर्थात राहोः वदनं मुखम त्रस्यति इति लक्षणया बोधः जायते। यदि आरोपित कचत्वान् इत्यादि बोधः भवति, राहुत्वेन राहोः बोधः नास्ति, तदा त्रासः न भवति, भयं न भवति इति कृत्वा आरोपादिकं नैव शाब्दबोध विषयः मानसबोधः इति ग्रंथान्तरे महान् विचारः वर्तते। प्रकृते इदमेव प्रतिपादनीयं। मनमते सिंहादिपदं यथाशक्त्या सिंहरूपं पशुविशेषं वक्ति, तथैव आरोपित प्रवृत्ति निमित्तम् आदाय शक्त्या एव माणवकम् अर्थं ब्रूते। अतः लक्षणा नांगीकरणीया, शक्य संबंध लक्षणा इति नास्ति, अपितु शक्यतावच्छेदक आरोपेव लक्षणा इति अस्माभिः अंगीक्रियते इति वैयाकरण राद्धान्तः। तत्र लक्षणा पदस्य प्रयोगः नास्ति इति न, लक्षणा इत्यस्य प्रयोगः क्रियताम्, किन्तु लक्षणा शब्दस्य यस्मिन् अर्थे नैयायिकैः वृत्त्यन्तरे प्रयोगः क्रियते तादृशः अर्थः अस्माकं नास्ति। अस्माकं तु
अप्रसिद्धासक्ति लक्षणा उच्यताम् अथवा शक्यतावच्छेदक आरोपः लक्षणापदेन उच्यताम् तावदेव। तदेव भक्ति अत्र पश्यतु। इदानीमस्ति द्रोणो बृहिरिति तु सिंहो माळवकः इतिवत् लक्षणया साधु लक्षणा च शक्यतावच्छेदक आरोपेव। एवञ्च इदानीं तत्र ग्रन्थस्य तत्र उपसंहारः क्रियते। इदानीं किमायातं नव्य हरिदीक्षित मते नागेश मते किमायातं प्रात्पदिकार्थ इत्यस्य अलिंगाः लिंग प्रवृत्ति निमित्तकाश्च शब्दाः उदाहरणम्। अर्थात उच्चैः निच्चैः अलिंगाः शब्दाः अथ च लिंग प्रवृत्ति निमित्तकाः स्त्री नपुंसक शब्दाः त्रयः ये सन्ति इमेव शब्दाः प्रात्पदिकार्थ मात्रे इत्यस्य उदाहरणम्। पुनः अन्ये सर्वे लिंगाद्याधिक्यस्य, अन्ये सर्वे अर्थात ये नियत लिंगकाः सन्ति अथवा अनियत लिंगका वा ये केचनपि शब्दाः सन्ति ते सर्वेपि शब्दाः तत्र तत्र लिंगमात्रे प्रथमा इत्यंशस्य उदाहरणानि सन्ति, न तु प्रात्पदिकार्थ मात्रस्य उदाहरणं। यथा दीक्षितेन भणितं दीक्षितेन अभाणी यत् नियतलिंगकाः कृष्णादयः शब्दाः प्रात्पदिकार्थ मात्रे इत्यस्य उदाहरणं तत्तु भाष्य विरुद्धं नैव ग्राह्यम्। अपितु नियतलिंगकाः अनियतलिंगका वा ये शब्दाः सन्ति ते सर्वेपि शब्दाः इदानीं लिंगादियाधिक्यस्य उदाहरणानि। अवगतम्? एवं सति सर्वेषाम् अर्थान् शब्दानां नानार्थकत्वं स्यात् तथा च सर्वत्रापि तात्पर्यस्यापि कारणता स्यात् सावधानः। किं किं शक्यतावच्छेदक आरोप एवं लक्षण यथा स्वीक्रियते एवं सति सर्वेपि शब्दाः नानार्थकाः स्युः। तेन किं किन्तु तथा सर्वत्र तात्पर्यस्यापि कारणता स्वीक्रियते। एवं अंगीकारित किमस्ति नानार्थकत्वं तु प्रसिद्धार्थगत शक्यतावच्छेदके नानात्वेव। किम् अवगतम्? तत्र प्रसिद्ध शक्त्या यथा हरिपदमस्ति अस्य बहवः अर्थाः प्रसिद्धाः सन्ति तर्हि प्रसिद्धार्थकेषु नानार्थकत्व व्यवहारः। यत्र अप्रसिद्धा शक्त्या तु सर्वेषां शब्दानाम् अनेकार्थाः भवितुमर्हन्ति। अपरोपि विषयः ज्ञायतां कश्चनपि शब्दः वस्तुतः नानार्थकः नास्ति। यावन्तः अर्थाः तावन्तः शब्दाः आनुपूर्व्यैक्यात् एकोऽयं शब्दः बहवर्थीति व्यवहारः। वस्तुतः तत्तदर्थ संबद्धः तत्तत् शब्दः भिन्नः भिन्नः एव इति मंजूषायां प्रतिपादयति नागोजी भट्टः। अवगतम्? इदानीं विषयत्रयम्। तत्र प्रसिद्धाः नाना अर्थाः सन्ति तदा नानार्थकत्वम्। प्रसिद्धाः नाना अर्थाः सन्ति तावन्मात्रेणापि नानार्थकत्वं नास्ति। यत्र प्रसिद्धाः शक्यतावच्छेदक धर्माः नाना तस्य शब्दस्य नानार्थकत्वं तद्यथा तच्छब्दः अस्य नाना अर्थाः प्रसिद्धाः सन्ति सर्वेपि अर्थाः तेन नानार्थकत्वं नास्ति। अवगतम्? अवगतम् अवगतम्। पुनश्च इतोपि योजनीयं तत्रापि वस्तुतः शक्यतावच्छेदकाः नाना किन्तु अननुगताः यत्र शक्यतावच्छेदकाः अनेके भवन्ति धर्माः तत्रैव नानार्थकत्व व्यवहारः। अब वस्तुतस्तु नानार्थकत्वं क्वापि नास्ति। तत्र प्रत्येकार्थ संबद्धः प्रत्येक शब्दः भिन्नः भिन्नः आनुपूर्व्यैक्यात् तत्र एकोऽयं शब्दः नानार्थकः इति व्यवहारमात्रम् इति ग्रन्थकाराणाम् अभिप्रायः। अवगतम्? अन्वयानुपत्ति इत्यादिकमेव अत्र अनुगमुखो भविष्यति इति भवताम् आशयः। अवश्यम् अवश्यम्। अतएव तात्पर्यम् अतएव सति तात्पर्ये लिखति भ्रांतोऽसि तात्पर्ये सति इति उक्तं मया। अस्तु। परिमाणग्रहणं परिच्छेदक मात्रोपलक्षणम् इदानीम् उक्तमेव अस्माभिः अत्र सूत्रे। यद्यपि भगवता पाणिनिना
परिमाण पदम प्रदत्तम। परिमाण शब्द से तु परिच्छेदक विशेषे अर्थे प्रयोगः भवति इति उक्तम् एव अस्माभिः। कुत्र भवति? ऊर्ध्वमानं किलोनुमानं परिमाणं तु सर्वतः। यदा सर्वतः परिच्छेदनं तदा परिमाणेषु परिमाण शब्दस्य प्रयोगः नास्ति। तथापि अत्र सूत्रे परिमाण शब्देन परिच्छेदक सामान्यं ग्राह्यम्। अन्यथा अनुमानादिवाचकाः तुलादि शब्दाः ये सन्ति तेभ्यः शब्देभ्यः प्रथमायाः सिद्धिर्न स्यात्। अतः तेभ्यः शब्देभ्यः प्रथमा साधनाय अत्र सूत्रे परिमीयते परिच्छिद्यते अनेन इति परिमाणम् इति व्युत्पत्त्या अत्र परिमाण शब्दः परिच्छेदक सामान्यपरः। अतएव परिमाण पदेन अनुमानादिवाचकानाम् अपि शब्दानां संग्रह तेभ्यः शब्देभ्यः अपि प्रथमाया सिद्धिर्जायते इति यत्र वदति। अयं विषयः सर्वेण शब्दः परिच्छेदक सामान्यपरः नागेशोऽपि ब्रवीति यत् परिमाण शब्दः परिच्छेदक सामान्यपरः। एवञ्च अत्र उक्तं परिमाण ग्रहणं परिच्छेदक मात्रोपलक्षणम् अर्थात काकेभ्यो दधिरक्षताम् इत्यादि सुवाक्येषु यथा काक पदम उपलक्षणं स्वबोधकत्वे सति श्वेतरः यः दध्युपघातकः पशुः तस्यापि बोधकं जीवस्य बोधकः तद्वत् प्रकृतेपि परिमाण पदम उपलक्षणम् अर्थात स्वबोधकत्वे सति परिमाण बोधकत्वे सति परिमाणेतरत् यत् अनुमानादि तस्यापि यत्र बोधकं परिमाण पदम वर्तते। अतः अवगतम् अत्र उपलक्षणं नाम स्वबोधकत्वे सति श्वेतर बोधकत्व एवञ्च परिमाण पदम तत्र परिच्छेदक मात्रस्य उपलक्षणं तद्ध्वनयन् आह एतावदेव सुवचम्। अत्र ग्रंथ पंक्ति एवं वर्तते। ग्रंथ पंक्तिं दृष्ट्वा भ्रांतिर्जायते। अत्र वस्तुतः दुर्गा प्रसादः अत्र पूर्वम आगता जा पंक्तिः तया पंक्त्या साकम् अत्र संबंधः नास्ति अपितु एतावत् पर्यन्तं ये विषयाः प्रतिपादिताः तैः साकं संबंधः वर्तते। अवगतम्? उपरि एतावदेव सुवचम् तद्ध्वनयन् आह अयं ग्रंथः पूर्वं मूल ग्रंथं पठित्वा पठतु अन्यथा एतावत् पर्यन्तं यत् पठितं तेन साकं वस्तुतः अस्य संबंधः नास्ति। अन्यथा यदि योजयामश्चेत् परिमाण ग्रहणं परिच्छेदक मात्रोपलक्षणं तद्ध्वनयन् आह एवं नास्ति। वस्तुतः अर्थे प्रथमा एतावदेव सुवचम् यदुक्तं तेन साकं संबंधः अस्ति। अवगतम्? अस्तु। अतएव पूर्वम् इदानीं मूलं पठामः अनन्तरम् इमां पङ्क्तिं पठामः। अवगतम्? इदानीं सर्वेपि विषयाः समाप्ताः। इदानीं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इत्यत्र प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य विचारः कृतः। परिमाण मात्रे प्रथमा इत्यस्य विचारः कृतः। लिंग मात्रे प्रथमा इत्यस्य विचारः कृतः प्राच्य नव्य दृष्ट्या। किंतु एकः अंशः अवशिष्टः तस्य अंशस्य विचारः अत्र दीक्षितेन न कृतः। केवलम् एकमेव पदं दत्वा तस्य व्याख्यानं कृत्वा विरमति भट्टोजी दीक्षितः। वस्तुतः अस्मिन् सूत्रे यदि सर्वापेक्षया व्याख्येयः कश्चन अंशः वर्तते स च अंशः वचन। वस्तुतः प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा अत्र सूत्रे वचन ग्रहणस्य फलं प्रयोजनम् अस्पष्टता अवश्यं प्रतिपादनीया। किंतु भट्टोजी दीक्षितेन अत्र प्रौढ़ मनोरमायां तद विषये किमपि न भणति। तस्य अभिप्रायः एतद् विषये यत्किमपि वक्तव्यमासीत् स सर्वोऽपि विषयः अस्माभिः कौमुद्यां प्रोक्तः। अतएव अमुं विषयम् अधिकृत्य न किंचित् ब्रूते।
किंतु शेखरकारः वस्तुतः अस्य कोऽभिप्रायः पुनश्च स्वस्य कोऽभिप्रायः एतत् सर्वं तत्र वक्ति। अत्र वचनं संख्या, तत्र वचनं संख्या इति तथैव प्राचां व्यवहारात् इत्युक्त्वा विरमति दीक्षितः। तत्र वचनं संख्या अभिप्रायः कः अस्ति, तत्र यथा पश्यतु, यस्य पदस्य शक्तिग्रहः कारितः भगवता पाणिनिना अस्मिन् अष्टाध्यायी नामके व्याकरणे तस्य पदस्य तस्मिन्नेव अर्थे शक्तिः अस्माभिः अवगम्यते, स एव अर्थः अवबुध्यते कृत्रिमा कृत्रिमयोः कृत्रिमे कार्य संप्रत्य। यथा वृद्धिरादैच् इति सूत्रं वर्तते, अत्र वृद्धिपदस्य आदैच रूपे अर्थे शक्तिः बोधिता भट्टोजि दीक्षितेन। अतएव वृद्धिरेचि मृजेर वृद्धि इत्यादिषु सूत्रेषु वृद्धिपदेन आदैचः एव बोध्यन्ते सर्वैः, न तु क्वापि वृद्धि रूपा क्रिया। वर्धन क्रियायाः वृद्धिपदेन व्याकरणे बोधः अस्माभिः न क्रियते, किंतु येषां पदानां शक्तिग्रहः पाणिनिना नैव कारितः, अतः तेषां पदानां लोके यस्मिन् अर्थे शक्तिग्रहः अस्माभिः कृतः तेन पदेन व्याकरणेपि स एव अर्थः अवगम्यते, नान्यर्थः। यथा दिव्यति, खनति, जयति, अपत्यम् इत्यादयः तत्र बहवः एवं भूताः शब्दाः प्रयुक्ताः सन्ति, येषां शब्दानां स एव अर्थः अस्माभिः अवगम्यते, भिन्नः अर्थः नावगम्यते। क्वचित् क्वचित् तु लौकिकस्यापि तत्र कृत्रिमस्य अकृत्रिमस्य उभयस्यापि बोधः इत्यपि अस्ति, किन्तु सामान्यतः येषां पदानां शक्तिग्रहः भगवता पाणिनिना नैव कारितः तत्तत्पदैः अस्माभिः लोके यादृशः अर्थः अनुभूतः तादृशः एव अर्थः अवगम्यते। तर्हि वचनपदस्य शक्तिग्राहकं किञ्चित् सूत्रम् अष्टाध्याय्यां नैव वर्तते। अतः वचनपदेन यथा लोके अर्थावगतिः तथा अत्रापि स्यात् इति कृत्वा तां भ्रान्तिं शमयितुम् आह वचनं संख्या इति। लोके वचनपदेन उच्यते यत्तद् वचनम्, अर्थात् वक्त्रा प्रयुक्ताः शब्द समूहाः वचन पदेन उच्यन्ते। अर्थात् वचनं नाम तत्र अस्माभिः प्रयुक्तः शब्दः, पदं, पद समूहः, वाक्यं वचन पदेन सामान्यतः लोके उच्यते, किन्तु तादृशः अर्थः अत्र वचन पदेन नैव विवक्षितः, अपितु यथा वृद्धि आदैचां संज्ञा, अतः वृद्धि पदोच्चारणे अत्र अष्टाध्याय्यां आदैचां बोधः न तु वर्धन रूपायाः क्रियायाः, तद्वत् वचनम् इत्यपि संख्यायाः संज्ञा। अत्र प्रकृते ये खलु छात्राः सन्ति, ये नूतनाः सन्ति, तेषां कृते यथा वृद्धिरादैच आदैच इति संज्ञी, वृद्धिरिति संज्ञा, वृद्धिरिति संज्ञा, आदैच इति संज्ञी, तथैव वचनं संख्या इति भट्टोजि दीक्षित प्रयुक्ते वाक्ये इदमपि शक्तिग्राहकं वाक्यं वचनं संख्या इति। अतः अत्रापि वचन इति शब्दः संज्ञा, संख्या इति शब्दः यः प्रयुक्तः स संज्ञि समर्पणाय, यथा आदैच इति शब्दः संज्ञिनं बोधयति तथैव संख्या शब्दः अत्र संज्ञिनं बोधयति, वचनेति शब्दः संज्ञां बोधयति। एवंच वृद्धिपदेन आदैचां बोधः तथैव
वचन पदेन सर्वत्र अथवा अत्र संख्यायाः बोधः जायते। कुतः वचनेति संज्ञा, संख्या इति संगी, अतः संज्ञा संगिनं बोधयति इति नियमेन यद्यपि सूत्रे वचन इति उक्तं किंतु वचन पदेन अस्माभिः संख्या रूपः अर्थः अवगम्यते। अतएव संख्या मात्रे प्रथमा वचन मात्रे प्रथमा इत्यस्य अंशस्य भट्टोजि दीक्षितेन कृतः वर्तते। किंतु इदानीं प्रश्नः समायाति, संख्या संगी वचनेति संज्ञा, अत्र संज्ञा संगी भावः, अयं संज्ञा संगी भावः पाणिनिना नैव बोधितः, कथं भवता ज्ञायते? तदा उक्तं प्राचाम व्यवहारात्, अर्थात पाणिनेः प्राक् ये वैयाकरणाः आसन् तेषां व्याकरण शास्त्रे संख्यायाः वचनमिति संज्ञा तैः संज्ञा कृता आसीत्, तया संज्ञया अत्रापि पाणिनिना व्यवहारः क्रियते। अतएव पूर्वं लिखितमपि सुऔजस् इत्यादीनां प्रथमादि संज्ञा प्राचीनैः कृता, ताभिः संज्ञाभिः अत्रापि अष्टाध्याय्यां व्यवहारः भवति। अतः क्वचित् क्वचित् पाणिनिना एवमपि कृतं यत् व्याकरण शास्त्रीय व्यवहारे अत्यन्तं प्रसिद्धाः तत्तत् प्राचीन व्याकरणेषु याः संज्ञाः ताः संज्ञाः अत्रापि आनीताः, ताभिः संज्ञाभिश्च अत्रापि भगवता पाणिनिना व्यवहारः कृतः वर्तते। यथा प्रथमा द्वितीया औङ्, तत्र औङ् इति संज्ञा औ औट् इत्यनयोः औङ् इति संज्ञा, आङ्गो न स्त्रियां ता इत्यस्य आङ् इति संज्ञा, इयं संज्ञा अत्र अष्टाध्याय्यां भगवता पाणिनिना नैव कृता वर्तते, अपितु आङ् संज्ञा, औङ् संज्ञा, प्रथमा संज्ञा, वचन संज्ञा बहव्यः ईदृश्यः संज्ञाः अन्येषु व्याकरणेषु कृताः सन्ति। तासां संज्ञानाम् अत्रापि व्याकरणे भगवता पाणिनिना प्रयोगः कृतः, तद्वत् तत्रापि वचन इत्यस्य प्रयोगः वर्तते। एवञ्च वचन मात्रे इत्यस्य संख्या मात्रे प्रथमा इत्यर्थः। अस्य उदाहरणानि किं? यद्यपि अमुं विषयम् अधिकृत्य अस्माभिः एकस्मिन् दिने विशिष्य वक्तव्यमस्ति ग्रन्थं विहाय, अन्यथा भवतां सन्देह निवृत्तिर्न भवति, तथापि ग्रन्थस्य किञ्चित् तु वैशिष्ट्यं वक्तव्यमेव भावः। तत्र संख्या मात्रे प्रथमा इत्यस्य उदाहरणानि भट्टोजि दीक्षितेन अन्यैर्वा एकः द्वौ बहवः इति उदाहरणानि दत्तानि सन्ति। अत्र सामान्यतः कौमुदीं ये पठन्ति तेषां कृते अत्र एक शब्दः वर्तते, एक शब्दात् संख्या रूपे अर्थे सुविभक्तिः। अत्र एकत्वं या संख्या तां संख्यां तत्र वक्तुम् इदानीं सुप्रत्ययः आगतः। एक शब्दात् एकत्व रूपे अर्थे सुप्रत्ययः, सुप्रत्यय कृते एकः इति रूपम्। पुनः द्वि शब्दात् द्वित्व रूपे अर्थे औविभक्तिः द्वौ इति रूपम्। बहु शब्दात् बहुत्व संख्यायां जस् विभक्तिः एवञ्च बहवः इति रूपम्। एवञ्च एकः द्वौ बहवः इति रूपाणि सिद्ध्यन्ति इति भवद्भिः सर्वैः ज्ञायन्ते। किन्तु अत्र प्रश्नः भवति, ये सर्वादौ प्रश्नः, अत्र महान् सन्देहः। प्रातिपदिकार्थ मात्रे प्रथमा इत्यंशेन प्रातिपदिकार्थे प्रथमा, लिंग मात्रे प्रथमा इत्यंशस्य अर्थः क्रियते प्रातिपदिकार्थापेक्षया यत्र लिंगम अधिकं भासते ततः प्रथमा। परिमाण मात्रे प्रथमा इत्यस्य नव्यमते प्रातिपदिकार्थापेक्षया यत्र परिमाणम अधिकं भासते ततोपि स्वार्थे प्रथमा। संख्या मात्रे तु संख्या मात्रे प्रथमा न तु संख्याधिक्ये प्रथमा, अयम् अर्थः दीक्षितेन नैव वर्णितः। कुतः? कुतः इति चेत् पश्यतु, तत्र तटः तटी तटम् इत्यत्र
लिंगम न प्रातिपदिकार्थ यतो हि नियतो उपस्थितिकः नास्ति। इदानीं कौमुदीं व्याचष्टे अयं जनः, तत्र कौमुदी ग्रन्थम् आदाय अहं ब्रवीमि, अतः नव्यमतेन इदानीं व्याख्यानं न योजनीयम्। इदानीं तन्मते नियतोपस्थितिकः प्रातिपदिकार्थः। तटः तटी तटमित्यत्र नियतोपस्थितिकः तट तटत्वं, लिंगम नियतोपस्थितिकं नास्ति। अतः प्रातिपदिकार्थापेक्षया अधिकं तत्र लिंगम प्रतीयते। एवं अस्ति। परिमाण ग्रहणं तु इष्टशाब्द बोधाय तत्र अन्या कथा। इदानीं संख्या तथा अस्ति किम्, एकः द्वौ बहवः इत्युदाहरणानि संख्या मात्रस्य वक्तव्यानि। अत्र एकत्वं संख्या, द्वित्वं संख्या, बहुत्वं संख्या किं नियतो उपस्थितिकं नास्ति। तदा उच्यते यस्मिन् संख्या रूपे अर्थे भवता प्रथमायाः एकवचनं, प्रथमायाः द्विवचनं, प्रथमायाः बहुवचनं क्रियते प्रथमा, सा संख्या अत्र नियतोपस्थितिका। एकत्वं नियतोपस्थितिकम् एक शब्दस्य, द्वित्वं द्विशब्दस्य नियतोपस्थितिकम्, बहुत्वं बहुशब्दस्य नियतोपस्थितिकम्। अतः प्रातिपदिकार्थापेक्षया यत्र संख्या रूपः अर्थः अधिकः भासते तदाधिक्ये प्रथमा इति अर्थः वक्तुं न शक्यते। यतो हि संख्यायाः अत्र नियतोपस्थितिकत्वात् प्रातिपदिकार्थत्वेन संग्रहात् प्रातिपदिकार्थाधिकः संख्या रूपः अर्थः न भवति। अतएव संख्याधिक्ये प्रथमा इति भट्टोजी दीक्षितेन अर्थः न कृतः, नवास्माभिः करणीयः। अतः अत्र संख्या मात्रे प्रथमा वक्तव्या। एवंच इदानीं एक शब्दात् एकत्व रूपां संख्यां वक्तुं प्रथमायाः एकवचनम् आनेयम्, द्विशब्दात् द्वित्व रूपां संख्यां वक्तुं प्रथमायाः द्विवचनम् आनेयम्, बहुशब्दात् तत्र बहुत्व रूपां संख्यां वक्तुं प्रथमायाः बहुवचनम् आनेयम्। किंतु क्रमेण एकत्वं, द्वित्वं, बहुत्वं तत्र संख्या रूपः अर्थः प्रकृतिभागे नैव उक्तः। तत्र एक प्रकृतिरेव एकत्व संख्यां ब्रूते, द्विप्रकृतिः द्वित्वं ब्रूते, बहुरूपा प्रकृतिः बहुत्वं ब्रूते। अतः प्रकृत्या एव संख्यायाः उक्तत्वात् अत्र उक्तार्थानाम् अप्रयोगः इति न्यायेन अत्र प्रथमा विभक्तिः न प्राप्नोति। अर्थात प्रथमायाः एकवचनं द्विवचनं बहुवचनं नैव प्राप्नोति। अतः अत्र उक्तार्थानाम् अप्रयोगः इति न्यायं बाधित्वा पुनः अत्र प्रथमा विधानाय वचनग्रहणं कृतम्। यदा वचनग्रहणं क्रियते तदा अनुवादाय यद्यपि एकत्व संख्या प्रकृत्या उक्ता वर्तते, द्वित्व संख्या द्विरूपया प्रकृत्या उक्तः वर्तते, तथैव बहुत्व संख्या बहुरूपया प्रकृत्या उक्ता वर्तते, तथापि ताम ताम संख्यां वक्तुं प्रथमायाः एकवचनं द्विवचनं बहुवचनं तत्र भवन्ति। एवं अत्र स्थिति फलतः किमागतम्, तत्र उक्तार्थानाम् अप्रयोगः इति न्यायस्य अनित्यत्वं विज्ञाप्य अत्र प्रथमा विधानाय सूत्रे वचनग्रहणं कृतम्। यदि अत्र वचनग्रहणं न क्रियते तदा संख्या रूपस्य अर्थस्य प्रकृत्या एव उक्तत्वात् तां संख्यां वक्तुम् अत्र प्रथमायाः एकवचनं द्विवचनं बहुवचनं न स्यात् इति कृत्वा अत्र वचनग्रहणम्। अतएव कौमुद्याम् उक्तम् इह उक्तार्थत्वात् विभक्तेः अप्राप्तौ वचनमिदम्। अर्थात एकः द्वौ बहवः इत्यादिषु संख्यावाचकेषु शब्देषु प्रकृतिभागैरेव एकत्व द्वित्व बहुत्व संख्यानाम् उक्तत्वात् उक्तार्थानाम् अप्रयोगः इति न्यायेन तत्र विभक्तयः प्रथमा विभक्तिः नैव प्राप्नोति।
अतः ताम प्रथमां विधातुम अत्र सूत्रे वचन ग्रहणम एवं सामान्यतः व्याख्यानम तत्र कौमुद्यां वर्तते, किंतु इदं व्याख्यानं नैव पर्याप्तम्। अहम् इदं ग्रन्थं पाठयित्वा अनन्तरं वचनग्रहणस्य केवलं व्याख्यानं कुर्मः, यतो हि यत्र बहवः पक्षाः सन्ति। प्राचां मते कथम अर्थसंगतिः, प्राचां मतेऽपि बहवः भेदाः सन्ति, यतो हि शेखर ग्रन्थं विना अस्य आशयः सम्यक् अवगन्तुं न शक्यते। किन्तु सामान्यतः कौमुद्यां यद् वर्तते तद् मया उक्तम्। अत्र मनोरमायां किमपि भट्टोजी दीक्षितेन नैव प्रतिपादितं, तथापि अस्माभिः अत्र प्रतिपादितम्। अत्र एतावदेव लिखितं वचनं संख्या इति तथैव प्राचां व्यवहारात्। अस्तु, अग्रे सरामः। इदानीं दीक्षित मतेन सर्वेषां पदानां व्याख्यानं जातम्। दीक्षित मतेन इत्यस्य को अभिप्रायः? दीक्षितः पाणिनेः हार्दम् उक्तवान्। पाणिने कस्तावत् अर्थः अभिप्रेतः, कानि च उदाहरणानि अभिप्रेतानि, तानि उदाहरणानि अत्र दीक्षितेन प्रदर्शितानि। इदानीं स्वमत्या भाष्यादि प्रमाणमादाय सूत्र घटकानि अन्यानि सर्वाणि पदानि प्रत्याख्यातुं प्रवर्तते भट्टोजी दीक्षितः। अर्थात प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति लंबायमाने सूत्रे अर्थे प्रथमा इति विहाय अन्यानि सर्वाणि पदानि निष्प्रयोजनानि। एतेषां पदानां प्रयोजनं नास्ति। अतः अर्थे प्रथमा लघुभूतमेव सूत्रं निर्मेयं। लंबायमानं यत् सूत्रं वर्तते पाणिनेः तत् केवलम् अदृष्टार्थं, व्युत्पत्ति वैसद्यार्थं, प्रपंचार्थं सूत्र घटकानाम् अन्येषां पदानां किंचित् प्रयोजनं नास्ति इति प्रतिपादयति इदानीं भट्टोजी दीक्षितः। तत्र वदति, भो अत्र सूत्रे कानि कानि पदानि व्यर्थानि? प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे प्रातिपदिकेति पदं, पुनश्च लिंगेति पदं, परिमाणेति पदं, वचनेति पदं, मात्रेति पदं, इमानि पदानि अनर्थकानि। केवलम अर्थेति पदं, प्रथमेति पदं, पदद्वय घटितमिदं सूत्रं निर्मेयं तावदेव पर्याप्तं। ते तावन्मात्रेण सूत्रेण सर्वेषां लक्ष्याणां सिद्धिः, सर्वेषां लक्ष्याणां संग्रहः। अतः सूत्र घटकानि अन्यानि सर्वाणि पदानि निष्प्रयोजनानि निरर्थकानि। तदेव वदति इदानीं इह सूत्रे नाम प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे अर्थे लिंगे च प्रथमा इत्येतावदेव स्वचम् इतरत् सर्वं त्यक्तुं शक्यम्। यह सूत्रे अर्थे लिंगे च प्रथमा एतावदेव अस्तु, इतरत् सर्वं यत् पदं प्रातिपदिकादि पदं तत्पदं त्यक्तुं शक्यते। इदानीं सूत्रं किं जातम्? अर्थे लिंगे च प्रथमा। तदा संदेहः भवति। पूर्वपक्षी पृच्छति, भो प्रातिपदिक इति पदं यदा दीयते तदा तु प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः, प्रातिपदिकार्थे च प्रथमा भवति। इदानीं कस्य अर्थे प्रथमा? अर्थेति उक्तम्, अर्थस्तावत् प्रातिपदिकस्यापि अर्थः भवति, धातोः अर्थः भवति, प्रत्ययस्यापि अर्थः भवति। कस्य अर्थः ग्राह्यः? अतः उक्तं संदेहः नास्ति भो। प्रातिपदिक पदस्य अदानेपि प्रातिपदिकस्य अर्थः ग्रहीतुं शक्यते। अतः प्रातिपदिक पदम् अनर्थकम्। कथं प्रातिपदिकस्य अर्थः धर्तुं शक्यते? तदा वदति अर्थे प्रथमा इति उच्यताम्। तदा जिज्ञासा भवति कस्य अर्थे? तदा एवं वक्तुं शक्यते अस्माभिः, यस्मात् स्वादयः भवन्ति तस्य अर्थे प्रथमा। एवं यदा भवति तदा पश्यामः
स्वादयः कस्मात् भवन्ति तदा ज्ञा प्रातिपदिकात् इति सूत्रम् अधिकृतं भवति स्वौजस मौढ इति सूत्रे। एवञ्च ज्ञन्तात् आवन्तात् प्रातिपदिकाच्च स्वादयः भवन्ति। एवञ्च फलतः इदम् आगतं प्रातिपदिकात् अथ च लिंगबोधक प्रत्यय विशिष्टाच्च स्वादयः भवन्ति। यथा शुद्धं प्रातिपदिकं राम कृष्ण इति लिंगबोधक प्रत्यय विशिष्टं शब्दस्वरूपं रमा गौरी तटी इत्यादीनि शब्दस्वरूपाणि। एभ्यः शब्दस्वरूपेभ्यः तत्र प्रथमा जायते। अतः यस्मात् स्वादयः विधीयन्ते तस्य अर्थे प्रथमा इत्यर्थः फलति। एवञ्च किमायातं प्रातिपदिकात् प्रथमा विधिः, अतः प्रातिपदिकस्य अर्थे प्रथमा। पुनश्च लिंगबोधक प्रत्यय विशिष्टात् प्रथमा विधिः, अतः लिंगबोधक प्रत्यय विशिष्टस्य अर्थे प्रथमा एवञ्च अर्थः भवति। एवं यदा अर्थः क्रियते तदा पश्यतु अत्र कृष्ण शब्दस्य जः अर्थः तस्मिन् अर्थेपि प्रथमा, रमा शब्दस्य जः अर्थः तस्मिन् अर्थेपि प्रथमा। तदा वदति भो तदा लिंगग्रहणस्य का आवश्यकता? प्रातिपदिकस्य अर्थस्तु तटः तटी तटम् इत्यत्र लिंगमपि अस्ति। अतः अर्थे इत्यनेनैव सिद्धे लिंगग्रहणं किमर्थम्? तदा पुनः वदति दीक्षितः यावत्पर्यन्तं सूत्रे लिंगपदं दत्तमस्ति तावत्पर्यन्तम् अर्थः नियतोपस्थितिकः एव ग्राह्यः। एवञ्च प्रातिपदिकस्य जः नियतोपस्थितिकः अर्थः अथ च लिंगबोधक प्रत्यय विशिष्टस्य जः नियतोपस्थितिकः अर्थः स एव अर्थः अत्र अर्थपद ग्राह्यः। एवञ्च इदानीं किं भवति पश्यतु, तत्र प्रातिपदिकस्य नियतोपस्थितिकः अर्थः रामः इत्यत्र राम रामत्वं पुंस्त्वं लिंगमपि अस्ति। प्रातिपदिकस्य नियतोपस्थितिकः अर्थः उच्चै उच्चैस्त्वमपि अस्ति। पुनश्च गौरीति शब्दादपि तटीति शब्दादपि अर्थे प्रथमा इत्यनेनैव प्रथमा। यतोहि तटीति यत् शब्दस्वरूपं तटीति यत् शब्दस्वरूपं तस्य स्त्रीत्वं नियतोपस्थितिकम्। यद्यपि पुंस्त्वं नपुंसकत्वं न नियतोपस्थितिकम्, तटः तटम् उभयत्रापि अदन्तं प्रातिपदिकम्। तत्र नियमेन स्त्रीत्वस्य पुंस्त्वस्य भानं नास्ति, किन्तु तटीति शब्दस्वरूपात् नियमेन स्त्रीत्वस्य भानम्। एवञ्च ये नियतलिङ्गकाः शब्दाः, ये च अव्यय शब्दाः, ये च लिंगबोधक प्रत्यय विशिष्टाः शब्दाः, ते सर्वेपि शब्दाः इदानीम् अर्थे प्रथमा इत्यस्य उदाहरणानि भवन्ति। भवद्भिः ध्यातव्यम्, अर्थे लिंगे च प्रथमा इत्यस्मिन् न्यासे तेपि अर्थे प्रथमा इत्यस्य उदाहरणानि। ये च शब्दाः नियतलिङ्गकाः तेपि शब्दाः अर्थे प्रथमा इत्यस्य उदाहरणानि। ये च शब्दाः लिंगबोधक प्रत्यय विशिष्टाः रमा गौरी श्यामा तटी, इमे सर्वेपि शब्दाः अर्थे प्रथमा इत्यस्य उदाहरणानि। ये च शब्दाः पुल्लिंगे नपुंसके च प्रयुज्यन्ते, यथा तटः तटं द्रोणः द्रोणम्, एवं भूता एव शब्दाः केवलम् इदानीं लिंग मात्रे प्रथमा इत्यंशस्य उदाहरणं भवन्ति, उदाहरणानि भवन्ति, न तु तत्र नियतलिङ्गकाः शब्दाः अथवा लिंगबोधक प्रत्यय विशिष्टाः शब्दाः तटी इत्यादयः शब्दाः अथ च अव्यय शब्दाः, इमे त्रिविधा अपि शब्दाः एतन्मते अस्मिन् न्यासे अर्थे प्रथमा इत्यस्य उदाहरणानि भवन्ति। दुर्गा प्रसादः जी गुरुजी। दुर्गा प्रसादः जी गुरुजी। नास्ति किम? हाँ गुरुजी। जी गुरुजी। मैं हाँ अश्विनी। हेलो गुरुजी। जी गुरुजी। क्या समझे बोलो, इसको अनुवाद करो।
कौन करेगा बढ़िया से अनुवाद? गुरुजी आप लाइव भी है, हाँ लाइव भी चल रहे हैं। हाँ चलने दीजिए, कोई बात नहीं, अनुवाद करने दीजिए, लाइव होने दीजिए। कौन बोलेगा इसमें से? अवगतम अस्तु अनंतरम वदन्तु भवन्तः। तत्र भयम् कः वदति? अहं राजेश चंद्र पोखरिया अस्मि। हाँ वदतु वदतु, किम् अवगतम्? सूत्रे अत्र सूत्रस्य आकारः अर्थे लिङ्गे च प्रथमा एतावदेव भवेत्। अस्ति अस्ति। तर्हि तदानीम् अर्थे इति ग्रहणेन पुनः लिङ्गे इति ग्रहणेन सर्वत्र प्रथमा भवितुम् अर्हति। अर्थे इति ग्रहणेन ये नियतलिङ्गिकाः शब्दाः सन्ति, पुनः अन्ये च ये शब्दाः यथा अलिङ्गाः ये शब्दाः, अलिङ्ग शब्दाः जे सन्ति अथ च नियत लिङ्गकाः जे शब्दाः सन्ति, पुनश्च अस्मिन् मध्ये लिङ्ग बोधक प्रत्यय विशिष्टाः जे शब्दाः सन्ति, त्रिविधा अपि शब्दाः अर्थे प्रथमा इत्यस्य उदाहरणानि। अवगतम्? यतो हि तटीति यत् शब्दस्वरूपं तेन शब्द तस्मात् शब्दस्वरूपात् स्त्रीत्वस्य नियमेन भानमस्ति। अतः तटी इत्यपि उदाहरणम् अर्थे प्रथमा इत्यस्य। केवलं यह शब्दः पुंसि नपुंसके च प्रयुज्यते, यथा तटः तटम्, अत्र प्रथमा अर्थे प्रथमा इत्यनेन न भवति। तत्र अदन्तं यत् तटेति प्रातिपदिकं तस्मात् प्रातिपदिकात् पुंस्त्वस्य नपुंसकत्वस्य वा नियमेन भानं नास्ति। अतः ईदृशाः एव शब्दाः इदानीं लिङ्गमात्रे प्रथमा इत्यंशस्य उदाहरणानि भवन्ति। अवगतम्? अवगतम्। तर्हि अग्रे चलामः। पश्यन्तु, अत्र बहवः विषयाः सन्ति, तत्र सावधानेन चेतसा श्रोतव्यम्। इह सूत्रे अर्थे लिङ्गे च प्रथमा इत्येतावदेव स्वचम्, इतरत् सर्वं त्यक्तुं शक्यम्। तथा हि अर्थे प्रथमा इत्युक्ते कस्य अर्थे इत्याकाङ्क्षायां यस्मात् स्वादिविधिः तस्येति लभ्यते। अयं विषयः उक्तः मया। अर्थे प्रथमा इत्युक्ते सन्देहः भवति, कस्य अर्थः? प्रातिपदिकस्य अर्थः, धातोरर्थः, प्रत्ययस्य अर्थः, कस्य अर्थः इति जिज्ञासायाम् एवं जिज्ञासा साम्यति। अर्थे प्रथमा इत्युच्यमाने कस्य अर्थे? तदा यस्मात् स्वादयः विधीयन्ते तस्य अर्थे। स्वादयस्य प्रातिपदिकात् लिङ्गबोधक प्रत्यय विशिष्टाच्च विधीयन्ते। एवञ्च किं फलति? प्रातिपदिकस्य अर्थे प्रथमा, लिङ्गबोधक प्रत्यय विशिष्टस्य अर्थे प्रथमा। सच अर्थः नियतोपस्थितिकः एव, यतो हि इदानीमपि सूत्रे लिङ्गग्रहणं कृतं वर्तते। अवगतम्? अतः अत्र प्रातिपदिकस्य जः अर्थः, लिङ्गबोधक प्रत्यय विशिष्टस्य जः अर्थः, तत्र उभौ अर्थौ नियतोपस्थितिकौ ग्राह्यौ। अतएव लिङ्गग्रहणस्य सार्थक्यं वर्तते। यतो हि तटः तटम्, अत्र अदन्तात् तत्पदिकात् पुंस्त्वस्य नपुंसकत्वस्य वा नियमेन भानं नास्ति। अतस्तत्र लिङ्गाधिक्ये प्रथमा विधानाय सूत्रे इदानीमपि न्यासभूते सूत्रे लिङ्गग्रहणम् आवश्यकम्। तथा हि अर्थे प्रथमा इत्युक्ते कस्यार्थे इत्याकाङ्क्षायां यस्मात् विधिः तस्येति लभ्यते। स्वादयश्च प्रातिपदिकात् लिङ्गबोधक प्रत्यय विशिष्टाच्च विधीयन्ते। स्वादयः कस्मात् कस्मात् भवन्ति? प्रातिपदिकात् भवन्ति। लिङ्गबोधक प्रत्यय विशिष्टाच्च विधीयन्ते। लिङ्गबोधक प्रत्यय विशिष्टा शब्दाः के सन्ति? लिङ्गबोधक प्रत्यय विशिष्टाः के भवन्ति? झटिति वक्तुं शक्यन्ते न वा? केवलं तावदेव। यथा गौरी रमा इत्यादि। मृणानि नदी। तत्र आबन्ताः आप इत्यनेन टाप चाप ङिस्, तावन्ताः चापन्ताः ङिस् ङिन्, पुनः ऊङ् ति। यद्यपि ति इति प्रातिपदिके आगच्छति, त्यन्तस्य तु ति प्रत्ययस्य तद्धिताधिकारे सत्वात् तत्र तद्धितान्तत्वेन प्रातिपदिक संज्ञा वर्तते। तथापि युनस्ति इत्यत्र तद्धिताधिकारः अनावश्यकः एव।
यतो हि प्रातिपदिक ग्रहणे लिंग विशिष्टस्यापि ग्रहणम् इति परिभाषया एव निर्भा इति उक्तं वर्तते। स्त्री प्रत्ययाः कति भवन्ति? पंच आपका अष्ट अष्ट अष्टौ एव भवन्ति वा अधिका भवन्ति? गणनां कृत्वा वदतु। अस्तु, गणना पूर्वं करणीया। किमस्ति स्त्री प्रत्यय प्रकरणे यावन्ता दृश्यन्ते तावतां किं स्यङ् अस्ति किन्तु स्यङ् मध्ये अस्फ इत्यपि अस्ति, किन्तु ततः अपि कश्चन पुनः प्रत्ययः आगच्छति, अतएव तयोः गणना प्रायेण न क्रियते, किन्तु तेपि तद्वदेव सन्ति, स्त्रियामेव भवन्ति। हेलो जी गुरुजी। अस्तु, इदानीं तर्हि आहत्य कति शब्दाः तर्हि कति अस् प्रत्ययाः सन्ति इति वक्तव्याः तत्र? मम भाति, भवतापि गणना कर्तव्या। अष्टौ स्पा प्रत्ययं जी स्पा प्रत्ययो विवर्तते इति कृत्वा वर्तते एव। नव नव भवन्ति। और पुनः तत्र स्यञ् इत्यपि अस्ति स्त्रियां, स्यङ् स्यङ् अपि अस्ति, पश्यतु तस्मिन्नेव अधिकारे नव भवन्ति। 10 भवन्ति भो। कृदन्ते ये 3 आदयः सन्ति तेषामपि गणनां कर्तुं शक्यते वा? न तत्र नास्ति। स्त्रियाम् इत्यस्य अधिकारे ये सन्ति तेषां विषये इमौ द्वौ वर्तन्ते। किन्तु यतो हि तत्र उभाभ्यां प्रत्ययाभ्यां पुनः कश्चन प्रत्ययः भवति, अतएव तयोः द्वयोः गणना प्रायेण अस्माभिः न क्रियते, किन्तु गणना करणीया बोधाय। अस्तु, इदानीं स्वादयश्च प्रातिपदिकात् लिंग प्रत्यय विशिष्टाच्च विधीयन्ते। अतएव अग्रे पृच्छति तर्हि लिंगग्रहणं किमर्थं? तदा वदति अर्थे लिंगे च प्रथमा इति न्यासेपि लिंगग्रहण सामर्थ्यात् तदर्थत्वञ्च ततो नियतो उपस्थितिकत्वमेव। अर्थात प्रातिपदिकस्य जः अर्थः लिंग बोधक प्रत्यय विशिष्टस्य जः अर्थः स अर्थः अत्र नियतो उपस्थितिकः एव ग्राह्यः। तदर्थत्वञ्च अर्थात प्रातिपदिकार्थत्वञ्च लिंग बोधक प्रत्यय विशिष्टार्थत्वञ्च ततः नाम प्रातिपदिकात् लिंग बोधक प्रत्यय विशिष्टाच्च नियतोपस्थितिकत्वमेव ग्राह्यं, न तु अनियतोपस्थितिकत्वम्। अतएव तटः तटम् इत्यत्र पुंस्त्वस्य नपुंसकत्वस्य नियमेन भानाभावात् लिंगस्य अर्थत्वं नास्ति तदा लिंगग्रहणेन लिंगाधिक्ये तत्र प्रथमा साधनीया। क्वचित् क्वचित् शब्दरत्ने एवं पाठः वर्तते, तटः तटस्तटं, स पाठः नैव सम्यक्। भवद्भिः तटी तटी इति तत्र तटी शब्दः निष्कासनीयः। तटः तटम् इत्येव उदाहरणं, लिंगोदाहरणं तु तटस्तटम् इत्येव। तटी इति क्वचित् क्वचित् ग्रंथे दत्तं। तटी इति शब्दः, हेलो, हाँ माता जी, नहीं उस गलत है, तटी को नहीं डालना चाहिए, हाँ नहीं डालना चाहिए, इसलिए कह रहा हूँ, कई जगह ऐसा दिया गलत है। तदर्थत्वञ्च नियतोपस्थितिकत्वमेव। इदानीम् अत्र एकः प्रश्नः भवति भो, दीक्षितः वदति भो, न केवलं लाघव मात्रम्, अत्र प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति पाणिनि प्रोक्तस्य सूत्रस्य स्थाने अर्थे लिंगे च प्रथमा इति लघुभूतः न्यासः यदा क्रियते तदा न केवलं मात्रा लाघवम् अपितु अपरमपि अनुकूलं फलं वर्तते। किं फलं? यच्च फलं यथा न्यास पक्षे न सिद्ध्यति, सूत्रेण तानि प्रयोजनानि वक्तुं न शक्यन्ते, यानि प्रयोजनानि इदानीम् अस्मिन् न्यासे सिद्ध्यन्ति, तानि च फलानि कानि इदानीं वक्ति दीक्षितः। तत्र भवद्भिः सर्वैः ज्ञायते इंद्र वरुण भव सर्व रुद्र इत्यादि सूत्रं वर्तते। अनेन सूत्रेण तत्र स्त्रियाम् इत्यस्य अधिकारः वर्तते। पुनः पुंयोगः, तत्र पुनश्च वार्तिकानि अपि तत्र लिखितानि सन्ति। हिमारण्योर महत्त्वे यवनान् लिप्यां, पुनः यवाद्दोषे
एवं रूपेण तत्र वार्तिकानि अपि सन्ति। तत्र दुष्टः यवः यवानी एवमेव यवना नहीं यवनानां लिपिः यवनानि पुनः यवनान् लिप्यां दुष्टः यवः यवानी इत्येव अस्ति। पुनः महद् हिमं हिमानि इंद्रस्य स्त्री इंद्राणी एवं भूताः तत्र प्रयोगाः भवन्ति। इंद्राणी इत्यत्र पुमयोगः प्रतीयते। पुमयोगः पुम संबंधः प्रतीयते, अर्थात पुमयोगः दाम्पत्य संबंधः। तत्र प्राचां मते अन्योपि संबंधः, नव्य मते नागेश मते तत्र दाम्पत्य संबंधः एव गृह्यते इति व्याख्यानम् अस्ति। तत्त्वन्यत् तत्रैव विचारयामि। किन्तु इंद्राणी इति कथनेन इंद्रस्य स्त्री, अत्र इंद्राणी इति शब्देन किं किं प्रतीयते? तत्र इंद्रः तत्संबंधी स्त्री तयोः दाम्पत्य संबंधः प्रतीयते। हिमानी इत्यत्र हिम स्त्रीत्वम् अथ च महत्त्वम् इमे अर्थाः प्रतीयन्ते। यथा न्यासे प्रातिपदिक इति पदं वर्तते, अत्र भवद्भिः सर्वैः ध्येयम्। तदा प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः गृह्यते। यथा न्यासे प्रातिपदिक इदानीं दीक्षितः प्रातिपदिक ग्रहणे लिंग विशिष्टस्यापि ग्रहणम् इति परिभाषां विस्मृत्य इदं वदति। न स्मरति तां परिभाषां। तां परिभाषां किंचित काल पर्यन्तं भवन्तः त्यजन्तु। अर्थात प्रातिपदिक शब्देन शुद्धं प्रातिपदिकं ग्राह्यं, न तु लिंगबोधक प्रत्यय विशिष्टं रमा श्यामा इत्यादि। अवगतं सर्वैः? यदा मूल ग्रंथस्य पाठनं भवति तदा प्रातिपदिक ग्रहणे लिंग विशिष्टस्यापि ग्रहणम् इमां परिभाषां विस्मृत्य मूल ग्रंथं पठन्तु। तां परिभाषां स्मरन्ति चेत् संदेहः भवति, ग्रंथ संगतिर्न भवति। अतएव शब्दरत्ने शंका क्रियते। इदानीं तां परिभाषां विस्मृत्य वयं पठामः। यत् प्रातिपदिकं शुद्धं प्रातिपदिकं, लिंगबोधक प्रत्यय विशिष्टं रमा इत्यादिकं प्रातिपदिकं नास्ति इति मत्वा वयं पठामः। अवगतम्? इयं स्थितिः। तदा यथा न्यासे प्रातिपदिकार्थे इति पदं वर्तते। प्रातिपदिकस्य अर्थः ग्राह्यः, न तु लिंगबोधक प्रत्यय विशिष्टस्य अर्थः। सोऽपि अर्थः लिंगग्रहणात् नियतो उपस्थितिकः ग्राह्यः। अर्थात प्रातिपदिकापेक्षया यह नियतोपस्थितिकः अर्थः स एव अर्थः ग्राह्यः तस्मिन्नेव अर्थे प्रथमा भवति। इदानीम् इंद्राणी इत्यत्र इंद्राणी इत्यस्य प्रातिपदिक संज्ञा न भवति, भवद्भिः सर्वैः ज्ञायते। कुतः? अर्थवदधातुर प्रत्ययः प्रातिपदिकम् इत्यत्र अप्रत्यय इति पदं वर्तते। तस्य पदस्य प्रत्यांत तदादि भिन्नम इत्यर्थः। अतः इंद्राणी इति प्रत्यांत तदादि। अयं च निष्प्रत्ययः नैव कृत प्रत्ययः न वा तद्धित प्रत्ययः। अतः उत्तर सूत्रेणापि प्रातिपदिक संज्ञा नास्ति, पूर्व सूत्रेणापि प्रातिपदिक संज्ञा नास्ति। अतः इंद्राणी इत्यत्र प्रातिपदिकं नास्ति। प्रातिपदिकं तावत् इंद्र शब्दः, तस्य नियतोपस्थितिकः अर्थः इंद्र इंद्रत्वं, तत्र स्त्रीत्वम् अथ च पुमयोगः इमौ द्वौ अर्थौ नियतोपस्थितिकौ न स्तः। अतः पुमयोगस्य तथैव हिमानी इत्यत्र महत्त्वं स्त्रीत्वं हिम शब्दस्य नियतोपस्थितिकौ अर्थौ द्वौ न वर्तते। अतः तदाधिक्ये अत्र प्रथमा न स्यात्। यदि लिंग मात्र इत्यंशेन प्रथमा क्रियते तदापि वक्तुं न शक्यते। लिंग मात्रस्य आधिक्ये भवति। इंद्राणी इत्यत्र पुमयोगस्य आधिक्यं, हिमानी इत्यत्र महत्त्वस्य आधिक्यं, पुमयोगः महत्त्वञ्च इमौ द्वापि अर्थौ तत्र नैव नियतोपस्थितिकार्थौ नैव लिंगरूपौ।
अतः प्रातिपदिकार्थ मात्रे प्रथमा लिंग मात्रे प्रथमा इत्यंशेन अत्र प्रथमा न सिद्ध्यति। यदा च अत्र प्रातिपदिक इति पदम न दीयते सामान्यम अर्थ इति पदम तदा तु प्रातिपदिकापेक्षयापि नियतोपस्थितिकार्थः धर्तुं शक्यते। लिंग बोधक प्रत्यय विशिष्टापेक्षयापि जः नियतोपस्थितिका अर्थः सोऽपि धर्तुं शक्यते। इदानीं पश्यतु किं भवति। इदानीं यद्यपि पुमयोगः इंद्र प्रातिपदिकस्य नियतोपस्थितिका अर्थः नास्ति, किंतु लिंग बोधक प्रत्यय विशिष्टः यह शब्दः इंद्राणी इति शब्दः हिमानी इति शब्दः तस्य तु पुमयोगः महत्वं नियतोपस्थितिकः अर्थः। यत्र यत्र इंद्राणी इति शब्दस्य प्रयोगः तत्र तत्र नियमेन पुमयोगस्य प्रतीतिः, यत्र यत्र हिमानी इति शब्दस्वरूपस्य प्रयोगः तत्र तत्र महत्वस्य नियमेन प्रतीतिर्भवति। अतः लिंग बोधक प्रत्यय विशिष्टस्य पुमयोगोपि नियतोपस्थितिकः हिमानी इति शब्दस्य महत्वोपि नियतोपस्थितिकम्। अतः अर्थे प्रथमा इत्यनेनैव इंद्राणी हिमानी उभयत्रापि प्रथमा सिद्ध्यति अस्मिन् न्यासे। किंतु यथा न्यास पक्षे अर्थस्तावत् प्रातिपदिकस्य नियतोपस्थितिकः ग्राह्यः हिमानी मृडानी इति तु प्रातिपदिकं नास्ति। अतः तस्य तदपेक्षया नियतोपस्थितिकार्थत्वमादाय प्रथमा कर्तुं न शक्यते। इदानीम् अस्माभिः प्रातिपदिक ग्रहणे परिभाषा तु विस्मृता एव। तां परिभाषाम् स्मरामश्चेत् दीक्षितस्य कथनं पुनरपि असंगतं भवति। सा शंका शब्दरत्ने उच्यते। अतः किंचित काल पर्यन्तं यावत् पर्यन्तं वयं मूल ग्रंथं पठामः तावत् पर्यन्तम् अस्माभिः इयं परिभाषा विस्मर्तव्या। अवगतम्? तदेव वदति यथा न्यासे इदं वदति एवञ्च मृडानी इत्यादौ पुमयोग महत्वादेरपि ज्ञन्तात् नियतभानेन प्रथमा सिद्ध्यतीति अपरम अनुकूलं फलम् यथा न्यासे तु स न स्यात्। अवगतम्? एतावत् पर्यन्तम् अर्थे प्रथमा लिंगे अर्थे च प्रथमा इति लघुभूतः न्यासः क्रियताम्। अस्य एकम् अपरं फलान्तरमपि प्रतिपादितम्। एतावत् पर्यन्तं भट्टोजि दीक्षितेन प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा अर्थम लिंगम प्रथमांच विहाय अन्यानि सर्वाणि पदानि खंडितानि। इदानीम् इतः अग्रे लिंगमपि अनर्थकमेव। सूत्रे लिंग पदमपि न दातव्यम्। अर्थे प्रथमा एतावदेव पर्याप्तम्। अत्र लिंग पदमपि न देयम् इति वक्ति अग्रे। लिंग पदं खण्डयितुम् अग्रे सरति यदि तु अर्थ शब्दः वृत्ति विषयपरः। अत्र उच्यते एतावत् पर्यन्तम् अस्माभिः अर्थ शब्देन नियतोपस्थितिकार्थः अंगीकृतः। इदानीं वदति नियत इति मास्तु। अर्थः यथा पूर्वम् अस्माभिः प्रतिपादितम्। प्रातिपदिक निष्ठ वृत्ति विषयः अर्थः, शक्ति विषयः अर्थः। सच अर्थः नियतोपस्थितिकः भवेत् अनियतोपस्थितिको वा भवेत्। प्रातिपदिक निष्ठ शक्ति विषयः यः अर्थः सः यः कोऽपि अर्थः गृह्यताम्। सर्वोऽपि अर्थः यदा गृह्यते वृत्ति विषयः अर्थः तस्मिन् च अर्थे प्रथमा तदा लिंगमपि प्रातिपदिक निष्ठ वृत्ति विषयः लिंगमपि प्रातिपदिकार्थे अंतर्भूतम् अर्थे अंतर्भूतम् अर्थे प्रथमा इति कथने लिंगेपि प्रथमा भवति। अतः लिंग ग्रहणमपि न कर्तव्यम्। इदानीं यद्यपि अर्थे प्रथमा इति न्यासे इदं सूत्रं घटमाने इत्यादौ कर्मादिषु अर्थेषु अपि प्राप्नोति तदा तत्र तत्र तानि तानि सूत्राणि अर्थे प्रथमा इत्यस्य बाधकानि भविष्यन्ति। यदा कर्मणि कर्मत्वस्य विवक्षा तदा कर्मणि द्वितीया, यदा कर्तृत्वस्य विवक्षा तदा कर्तृकरणयोस्तृतीया, यदा कर्मादीनां विवक्षा नास्ति स्वार्थ मात्रस्य विवक्षा
जाते व्यक्ते लिंगस्य तावन् मात्र विवक्षा तदा तु अर्थे प्रथमा इत्यनेन प्रथमा भवति तदा लिंग ग्रहणमपि न कार्य तदेव वदति। यदि तु अर्थ शब्दः वृत्ति विषयपरः वृत्तिस्तावत् शक्तिर्लक्षणा च वृत्तेः द्वैविध्यं प्रतिपादितं तत्र लक्षणा वृत्तिर्भवति लक्षणा वृत्तिरस्ति अन्येषां मते इति प्रतिपादनाय लक्षणायाः निगदनम्। अत्र वृत्तेः यद्वैविध्यं प्रतिपादितं तत् स्वरूप कथनं वृत्तेः द्वैविध्यं भवति इति कृत्वा प्रतिपादनं प्रकृते उपयोगः नास्ति लक्षणायाः प्रथमा विषये उपयोगिता नास्ति यतो हि शक्यार्थे संसाधितस्य पदस्य पुनर्लक्षणा भवति पदप्रयोग काले यदा प्रथमा आनीयते तदा तु शक्यार्थ मात्रं विवक्षितं भवति शक्यार्थ मात्रम् आदाय प्रथमा भवति प्रथमायाः आनयने लक्षणायाः उपयोगिता नास्ति लक्षणायाः यद्वैविध्यं वृत्तेः यद्वैविध्यम् उक्तं तत्तु स्वरूप कथनं वस्तुतः अत्र छात्राः शंकां कुर्वन्ति मनमते तु तथापि नास्ति मनमते तु वृत्तेः द्वैविध्यं शक्तिः व्यञ्जनाच्च लक्षणापि नास्ति किन्तु परमतेन लक्षणा अस्ति यथा नैयायिकैः तत्र वृत्तेः द्वैविध्यं शक्ति लक्षणा अतः तावदुक्तं किन्तु अत्रापि इतोपि अनुसन्धेयं वस्तुतः लक्षणायाः प्रकृते उपयोगिता नास्ति तर्हि स्वरूप कथनमपि किमर्थम् अनावश्यकमेव भाति अतएव अत्र बहु न किंचित ब्रूते शब्दरत्नकारः अन्य टीकाकारो वा केवलम् एतावदेव वदति वृत्तेः द्वैविध्यं यत् प्रतिपादितम् एतत् वस्तुस्थिति कथनं स्वरूप कथनं न तु प्रकृतोपयोगी अग्रेपि किंचित वदति तदपि प्रकृते उपयोगिता नास्ति लक्षणा तु गौणी तु लक्षणान्तरभूता पृथग् वा अस्तु भवद्भिः ज्ञायते एव यत्र लक्षणा भवति एका शुद्धा अपरा च गौणी इति साहित्यिकैः उच्यते लक्षणायाः द्वैविध्यं प्रतिपादितं नैयायिकैः एका एव लक्षणा शक्य संबंध रूपा लक्षणा सा च लक्षणा साक्षात् संबंध रूपा भवेत् परंपरा संबंध रूपा वा भवेत् गंगायां घोषः इत्यत्र साक्षात् सामीप्य संबंधः अत्र सिंहो माळवकः इत्यत्र स्ववृत्ति गुण सदृश गुणवत्वं परंपरा संबंधः किंतु संबंधस्तु अस्त्येव अतः शक्य संबंधः लक्षणा पर्याप्तम् ते वदन्ति यत्र साक्षात् संबंधः सा लक्षणा शुद्धा उच्यते यत्र गुणद्वारा संबंधः परंपरा संबंधः सा गौणी यथा सिंहो माळवकः इत्यत्र लक्षणायाः एव भेदः भेदद्वयम् किन्तु मीमांसकाः वदन्ति साक्षात् संबंधः लक्षणा यत्र गुणकृतः संबंधः परंपरा संबंधः सा गौणी नैव लक्षणा पृथगेव वृत्तिः वृत्त्यन्तरम् अत्र ग्रंथकारः वदति गौणी गौण्याः लक्षणायाम् अन्तर्भावः भवेत् अथवा सा गौणी वृत्त्यन्तरं वा भवेत् अत्र उपयोगिता नास्ति अन्याय्यं कथा अत्र प्रकृते केवलं शक्तेरेव उपयोगः यतो हि शक्यार्थे पदस्य संसाधनं पद प्रयोग काले अन्वयानुपत्ति ज्ञान पूर्वकं लक्षणा अनन्तरं भवति वृत्तिस्तु शक्तिर्लक्षणा च गौणी तु लक्षणान्तरभूता पृथग् वा वस्तु त्रिकम प्रातिपदिकार्थ इत्याश्रियते तदा लिंग इत्यपि मास्तु आइए आप प्रणाम करिए माता जी आगच्छतु अभी रुक जाइए थोड़ा देर वृत्तिस्तु शक्तिर्लक्षणा च गौणी तु लक्षणान्तरभूता पृथग् वास्तु त्रिकम प्रातिपदिकार्थ इत्याश्रिय तदा लिंग इत्यपि मास्तु तदा लिंग ग्रहणमपि नावश्यकम् लक्ष्याणां विचित्रत्वेपि लक्ष्यति लक्ष्याणां वैचित्र्यं यदि अस्ति तदापि दोषः नास्ति लक्ष्याणां वैचित्र्यं तावत् किं क्वचित् लिंगस्य नियमेन उपस्थितिः
क्वचित लिंगस्य अनियमेन उपस्थितिः एवं विधे वैचित्र सत्त्वेपि दोषः नास्ति। यतो हि वृत्ति विषयः अर्थः गृह्यते, शक्ति विषयः अर्थः गृह्यते, लिंगम नियतोपस्थितिकं भवेत् अनियतोपस्थितिकं वा भवेत्, लिंगमपि शक्ति विषयः सोपि प्रातिपदिकार्थः प्रातिपदिकार्थे अंतर्भूतम्, अतः अर्थे प्रथमा इति कथनेन लिंग रूपे अर्थेपि प्रथमा सिद्ध्यति। इदानीं लिंग ग्रहणमपि न करणीयम्। त्रिकं प्रातिपदिकार्थ इत्याश्रियते तदा लिंग इत्यपि मास्तु, लक्ष्याणां विचित्रत्वेपि न क्षतिः नियमांश त्यागात्, तथा च अर्थे प्रथमा इत्येव सारम्। अतः अर्थे प्रथमा इत्येव सारम् इतना कह करके दीक्षित जी फंस गए, अपने ही सिद्धांत को अपने से विरुद्ध बना दिया। थोड़ा सा 2 मिनट हिंदी में बता देता हूं। अब कहते हैं कि अर्थे प्रथमा से काम चल जाएगा। अब बताइए, द्रोणो ब्रीहि में यदि इष्ट शाब्द बोध के लिए परिमाण ग्रहण यथान्यास में आवश्यक है, तो इस समय भी परिमाण ग्रहण को रखना ही पड़ता है। लेकिन अर्थे प्रथमा इत्येव सारम कहने से लगता है कि परिमाण ग्रहण यथान्यास पक्ष में भी इष्ट शाब्द बोध के लिए नहीं है। शाब्द बोध की सिद्धि लक्षणा के द्वारा हो जाएगी, परिमाण ग्रहण की आवश्यकता इष्ट शाब्द बोध के लिए नहीं है। यदि इष्ट शाब्द बोधाय परिमाण ग्रहणम आवश्यकम यथान्यास पक्षे, तदा अस्मिन् पक्षेपि इष्ट शाब्द बोधाय परिमाण ग्रहणम कार्यमेव अनेन सिद्ध्यति। यथान्यास पक्षेपि लक्षणया शाब्द बोधा भवितुमर्हति, अतः इष्ट शाब्द बोधाय परिमाण ग्रहणम नास्ति। दीक्षितेन यत् प्रोक्तम तत्स्ववाक्यादेव तन्मतं विरुद्धम इति भाति। तथा च अर्थे प्रथमा इत्येव सारम्। द्रोणो ब्रीहि इत्यपि द्रोण शब्दस्य तत्परिमिते उपचारात् इत्यस्य शक्यतावच्छेदका आरोपात् सिद्धम्। गौरवाहिकः इतिवत् यथा गो शब्दस्य शक्यतावच्छेदकं गोत्वं बाहिके आरोप्यते, अतः बाहिकोपि शक्तया गो शब्देन उच्यते। अथवा गोपदस्य यः शक्यार्थः तस्मिन् अर्थे प्रथमा आगच्छति, अनन्तरं लक्षणां कृत्वा गौरवाहिकः इति प्रयोगः। तद्वत् द्रोणः इत्यत्र अर्थे प्रथमा, अनन्तरं यदा भेदान्वयः न संभवति तदा द्रोणपदस्य द्रोणपरिमिते लक्षणां कृत्वा अन्वयः सम्पादनीयः। एकः द्वौ इदानीम् अस्तु, अयं विषयः स्वः उच्यते सम्यक्, यतो हि संख्या विषये इतः एव उच्यते। अथवा सामान्येन वदामि, इदानीं किञ्चिदेव ग्रन्थः अस्ति, अस्तु सामान्येन वदामि, पुनः चर्चा क्रियते। एकः द्वौ इत्याद्यपि न केवला प्रकृतिः प्रयोक्तव्या इति निषेधादेव सिद्धम्। इदानीं वदति अत्र एकः द्वौ बहवः इत्यत्रापि प्रथमा भवति। कुतः? यद्यपि प्रकृतिभागेन संख्यारूपः अर्थः उक्तः, तथापि पदत्व संपादनाय अस्माभिः विभक्तिः क्रियते। कुतः? न केवला प्रकृतिः प्रयोक्तव्या, न केवलोपि प्रत्ययः प्रयोक्तव्यः। तत्र एक द्वि बहुशब्दानां अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इत्यनेन प्रातिपदिक संज्ञा कृता वर्तते। अतः स्वादि प्रकृतित्वम् अत्र ज्ञातम्। अतः केवलायाः तत्र प्रकृतेः प्रयोगो न भवति। अनेन न्यायेन न केवला प्रकृतिः प्रयोक्तव्या इति न्यायेन, अतः अत्र पद साधुत्वार्थिका विभक्तिः आगच्छति। तत्रापि प्रथमा एव भवति। अतः एक शब्दात् सुविभक्तिः, द्विशब्दात् औविभक्तिः, बहुशब्दात् जस विभक्तिः। किन्तु अत्र एकः संशयः भवति, यदि पद साधुत्वार्थक विभक्ति रुच्यते तर्हि एक शब्दात् जस कथं न भवति। किन्तु वस्तुतः अयमपि अत्र संदेहः नास्ति। किमायातम् औत्सर्गिकम् एकवचनं भवेत् तर्हि एकः इत्यत्र तु सम्यक्। अतएव नागेशेन एक शब्दे शंका न कृता, द्वयादि शब्देभ्यः इत्युक्तम्। द्वि बहु शब्दे द्वयादि शब्देभ्यः अपि औत्सर्गिकम् एकवचनं स्यात्।
तत्र औ द्विशब्दात् औ विभक्तिः बहु शब्दात् जस् विभक्ति कथं स्यात् यदि साधुत्व मात्रं प्रयोजनं तर्हि सु एव सर्वत्र स्यात् अथवा वचन विपर्ययः स्यात् तदा उच्यते न्यायः एकः वर्तते अनन्वितार्थक विभक्ति कल्पनापेक्षया अनुवादक विभक्ति कल्पनम् आवश्यकम् किमस्ति एकः नियमः वर्तते एवं पश्यन्तु द्विशब्दात् सुप्रत्ययः यदा क्रियते तदा द्विशब्दः द्वित्व विशिष्टम अर्थम ब्रूते एक शब्दः एकत्वं ब्रूते प्रकृत्यर्थः द्वित्व विशिष्टः द्वित्व विशिष्टे एकत्वस्य अन्वयः बाधितः प्रत्यार्थस्य प्रकृत्यर्थे अन्वयो न भवति अतः अनन्वितार्थकः प्रत्ययः अप्रत्ययानाम् एष स्वभावः प्रकृत्यर्थान्वित स्वार्थ बोधकत्वं प्रत्ययः किन्तु अत्र प्रत्यार्थस्य प्रकृत्यर्थे अन्वयः एव न स्यात् एतावता अनन्वितार्थक विभक्ति कल्पनापेक्षया अनुवादक विभक्ति कल्पनम न्याय्यम् अतः एक शब्दात् सु प्रत्ययो भवति द्विशब्दात् औ प्रत्ययः भवति बहु शब्दात् जस् प्रत्ययः भवति अतः याम संख्यां प्रकृति ब्रूते तामेव संख्यां अनुवदति सुप्रत्ययः याम संख्यां द्वित्व संख्यां द्विशब्दः भक्ति तामेव संख्यां औ शब्दः अनुवदति बहु शब्दः याम संख्यां वदति बहुत्व संख्यां तामेव बहुत्व संख्यां जस विभक्ति अनुवदति अतः अनुवादक विभक्ति कल्पनमेव न्याय्यम् अतः एक द्वि बहु शब्देभ्यः वचन विपर्ययो नास्ति अतः एक शब्दात् सु एव भवति द्विशब्दात् औ एव भवति बहु शब्दात् जस् एव भवति अतः वचन ग्रहणमपि न कार्यम् अत्र भवतां कृते केवलम् स्मारयामि यथा पद साधुत्वार्थिका एक द्वि बहु शब्देभ्यः प्रथमा विभक्तिर्भवति तथा अभेदानुकरणे विभक्ति कथन न भवति यथा भूसत्तायां तदा तत्र उत्तरं दातव्यं प्रत्ययं विना प्रकृतेः प्रयोगो न भवति यत्र प्रकृतित्वमेव नास्ति तस्य तु प्रयोगः भवितुमर्हति एक द्वि बहु शब्दानां प्रातिपदिक संज्ञा जाता अतः स्वादि प्रकृतित्वं तत्र निश्चितम् अतः तेषां शब्दानां प्रत्ययं विना प्रयोगः नास्ति अभेदानुकरणे तु अनुकरणानां प्रातिपदिक संज्ञा एव नास्ति अतः तत्र प्रकृतित्वमेव नास्ति अतएव प्रत्ययं विनापि अभेद पक्षे अनुकरणानां साधुत्वम् अस्ति अतएव अपदं न प्रयुञ्जीत इत्यत्र असुबन्तं अतिगन्तं न प्रयुञ्जीत इत्यर्थो नास्ति अपरिनिष्ठितं न प्रयुञ्जीत इत्येव अर्थः इति ध्येयं भवद्भिः अन्यथा कश्चन पृच्छति न केवला प्रकृतिः प्रयोक्तव्या अत्र नियमः प्रवर्तते भवादि शब्दे कथं न यद्यपि अयं विषयः प्रत्ययः परश्च इत्यादिषु शेखरे प्रतिपादितः वर्तते एवञ्च एको द्वौ इत्यादि अपि न केवला प्रकृतिः प्रयोक्तव्या इति निषेधादेव सिद्धम् अनन्वितार्थक प्रयोगापेक्षया अनुवादक मात्र प्रयोगस्य न्याय्यत्वात् एवञ्च एवं मात्र ग्रहणमपि व्यर्थम् इदानीं वचन ग्रहणं व्यर्थं मात्र ग्रहणमपि व्यर्थं कुतः तत्र प्रातिपदिकार्थाधिक्ये लिंगाधिक्ये परिमाणाधिक्ये प्रथमा न भवेत् एतदर्थं मात्र ग्रहणं तदा वदति भो प्रातिपदिकार्थाधिक्ये यदि प्रथमा स्यात् तर्हि संबोधनाधिक्येपि प्रथमा भवितुमर्हति संबोधने च सूत्रं व्यर्थं तदेव व्यर्थं सद् ज्ञापयति प्रातिपदिकार्थाधिक्ये प्रथमा चेत् तर्हि संबोधनाधिक्ये अतः कर्माद्याधिक्ये प्रथमा न भवति तदर्थं मात्र ग्रहणमपि व्यर्थमेव एवञ्च एतत् सूत्र घटकानि अर्थे इति पदं मात्रेति पदम् इति पदद्वयं विहाय अन्यानि सर्वाणि पदानि भट्टोजि दीक्षितेन खण्डितानि इदञ्च खण्डनं भाष्य सम्मतं भाष्य विमतं नास्ति इति शब्दरत्नकारेण स्वयमेव प्रतिपाद्यते यदा वयं शब्दरत्नग्रन्थं पठामः अस्तु श्वः पुनः अत्रैव
स्वयं सर्वे मिलामः। प्रणाम गुरुजी। जय हो, जय हो। जब गुरुजी सिद्धार्थ सादर प्रणाम, बहुत सुंदर लगा।